हरिः ओम्। नमः सर्वेभ्यः। अष्टाध्यायीपरिचयः इत्यस्य अद्य 43तमः पाठः। अस्मिन् वर्गे सुबन्तप्रक्रियायां जायमानानां वर्णकार्याणाम् अध्ययनं कुर्मः। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अस्माकं वर्गस्य द्वे प्रयोजने अष्टाध्याय्याः आहत्य षट्शतस्य सूत्राणां व्याख्यासहितम् उदाहरणसहितं च अध्ययनं, तथा च अष्टाध्याय्याः प्रथमाध्यायस्य प्रथमपादस्य द्वितीयपादस्य च कण्ठस्थीकरणम्। सुबन्तप्रकरणस्य अध्ययनं पूर्वस्मिन् सप्ताहे प्रारब्धं। तत्र एकस्मिन् वर्गे सुप् प्रत्ययानां विषये चर्चा अस्माभिः अक्रियत। तदनन्तरं द्वितीये च वर्गे प्रातिपदिकसंज्ञायाः विषये विस्तरेण अध्ययनं कृतम्। तत्र सुबन्तप्रक्रिया नाम किम् इति पृष्टे प्रातिपदिकं तथा सुप् प्रत्ययः एतयोः मेलनं कथं भवति इत्यस्य अध्ययनम् इति उत्तरं दातुं शक्यते। एकस्मिन् वर्गे सुप्रत्ययानाम् अध्ययनं कृतम्, एकस्मिन् वर्गे प्रातिपदिकानाम् अध्ययनं कृतम्। इदानीम् अद्य आरभ्य अवशिष्टेषु सर्वेषु अपि वर्गेषु तत्र मेलनं कथं भवति, द प्लस् सैन् एण्ड द प्रोसेस् ऑफ कॉम्बिनेशन इत्यस्य अध्ययनं कुर्मः। तत्र अस्यां सुबन्तप्रक्रियायां विद्यमानानि मुख्यानि सोपानानि एतेषां क्रमेण एव प्रयोगः करणीयः। तत्र सर्वप्रथमं तु प्रातिपदिकसंज्ञा। यस्मात् शब्दात् सुप् प्रत्ययः विधीयते तस्य अर्थवदधातुरप्रत्ययः प्रातिपदिकं नो चेत् कृत्तधितसमासाश्च इत्येताभ्याम् उचितेन सूत्रेण आदौ प्रातिपदिकसंज्ञा कर्तव्या। तस्य अध्ययनं पूर्वस्मिन् वर्गे जातं। तदनन्तरं सुप् प्रत्ययविधानं विवक्षाम् अनुसृत्य, इत्युक्ते तृतीया विभक्तेः विवक्षा अस्ति, सप्तमी विभक्तेः विवक्षा अस्ति इति प्रकारेण विवक्षाम् अनुसृत्य एवमेव एकवचनस्य इत्युक्ते एकसङ्ख्याङ्कपदार्थस्य निर्देशस्य विवक्षा अस्ति, द्विसङ्ख्याङ्कस्य विवक्षा अस्ति इत्येतेन प्रकारेण वचनसम्यकस्य अपि विशिष्टस्य प्रत्ययस्य अत्र विवक्षां कृत्वा विधानम् इत्युक्ते तस्य योजनं क्रियते इति विषयः अपि अस्माभिः पूर्वेषु वर्गेषु दृष्टः। तदनन्तरम् अग्रे वर्तते सुप् प्रत्ययस्य आदेशाः। प्रातिपदिकं प्लस् सुप् प्रत्ययः इत्यस्यां स्थितौ आदौ सुप् प्रत्ययस्य भिन्नाः आदेशाः भिन्नैः सूत्रैः उक्ताः वर्तन्ते। तत्र जस् तथा शस् प्रत्यययोः नपुंसकलिङ्गस्य सन्दर्भेण षि इति आदेशः भवति इति अस्माभिः दृष्टं। जश्शसोः षिः इति सूत्रमपि अधीतम्। अन्ये अपि केचन आदेशाः सन्ति। औ प्रत्ययस्य कुत्रचित् षि आदेशः भवति, दीर्घ ईकारः अस्ति। टा प्रत्ययस्य कुत्रचित् इन आदेशः भवति, ङे प्रत्ययस्य कुत्रचित् य आदेशः भवति। अनेन प्रकारेण भिन्नाः आदेशाः जायन्ते। एतेषां विषये अग्रे अध्ययनं कुर्मः। एतादृशं सुप्रत्ययस्य आदेशः क्रियते चेत् तदनन्तरम् अङ्गकार्यं प्रवर्तते। अष्टाध्याय्यां षष्ठाध्यायस्य चतुर्थात् पादात् आरभ्य सप्तमाध्यायस्य परिसमाप्तिं यावत् अङ्गस्य इति अधिकारः वर्तते। अस्मिन् अधिकारे यानि कार्याणि उक्तानि सन्ति तानि सर्वाणि अपि अङ्गकार्याणि नाम्ना ज्ञायन्ते। तत्र सामान्यानि अङ्गकार्याणि बहूनि सन्ति। सामान्यानि इत्युक्ते विशेषा संज्ञा तत्र तेषां कृते न वर्तते, केवलम् इदम् अङ्गकार्यम् इति नाम्ना तस्य विधानं कृतमस्ति। परन्तु तैः अङ्गकार्यैः सह अन्यानि विशिष्टानि अङ्गकार्याणि अपि अस्मिन् अङ्गाधिकारे वर्तन्ते। यथा सर्वनामस्थानकार्यम् इत्युक्ते सर्वनामस्थानसंज्ञके परे अङ्गस्य यद् कार्यं भवति तद् सर्वनामस्थानकार्यं नाम्ना ज्ञायते। नदीकार्यं विशिष्टानां प्रातिपदिकानां विशिष्टेषु स्थलेषु नदी इति संज्ञा भवति। नदी इति व्याकरणशास्त्रस्य एका संज्ञा अस्ति, नाट् टु बि कन्फ्यूस्ड् वित् रिवर्। यथा वृद्धिः गुणः इति संज्ञा तथैव नदी इति एका संज्ञा अस्ति। तया तस्याः संज्ञायाः सन्दर्भेण किञ्चित् कार्यमुक्तमस्ति। इयं संज्ञा अस्माभिः अग्रे एकस्मिन् वर्गे अवश्यं पठ्यते। एवमेव घी, नाट् इंग्लिश् घी, संस्कृतं घी इति अपि एका संज्ञा अस्ति। घी संज्ञायाः आधारेण अपि किञ्चित् कार्यं तत्र उच्यते।
भ इति संज्ञा पूर्वस्मिन् वर्गे अधीता, अद्य पुनरेकवारं स्मारयामि। भ इति संज्ञायाः सन्दर्भेण अपि भस्य इत्यस्मिन् अधिकारे विशिष्टं कार्यं वर्तते। सो दिस इज द मोस्ट इम्पॉर्टेंट स्टेप, मुख्यतमः सोपानः, यत्किमपि विशेषरूपेण परिवर्तनम् अस्माभिः दृश्यते। यथा राम प्लस टा इत्यत्र रामेण इति भवति, राम प्लस ङसि इत्यत्र रामात् इति भवति, नदी प्लस ञे नद्यै इति भवति। यत्किमपि विशेषरूपेण परिवर्तनं भवति, यत् केवलं सन्धिकार्यस्य आधारेण ज्ञापयितुं समर्थयितुं न शक्यते, तत्सर्वम् अङ्गकार्यस्य सोपाने अङ्गकार्यस्य सूत्रैः सम्भवति, जायते। अतः अङ्गकार्यस्य विशेषरूपेण अध्ययनं अस्माभिः अग्रे करिष्यते। तदनन्तरं वर्तते वर्णकार्यं। वर्णकार्यम् इत्युक्ते मुख्यरूपेण सन्धिकार्यं। सन्धिकार्यस्य बहूनि सूत्राणि, इको यणचि एचो यवा यावः इत्यादीनि अस्माभिः सन्धिप्रकरणे अधीतानि एव सन्ति। तेषाम् उपयोगः अत्र पुनः पुनः अस्माभिः करिष्यते। तदनन्तरं विशिष्टानि सुबन्तप्रक्रियायाः कृते अपि वर्णकार्याणि सन्ति। यथा अमिपूर्वः इति अस्ति, प्रथमयोः पूर्वसवर्णः इति अस्ति, अतो गुणे इति अस्ति। इत्येतेषां वर्णकार्याणाम् अद्य अस्मिन् वर्गे अस्माभिः अध्ययनं करिष्यते। एतानि सर्वाणि वर्णकार्याणि अङ्गकार्यात् अनन्तरं प्रयोक्तव्यानि। तदनन्तरं च अन्ते त्रिपादिकार्याणि सन्ति। पदकार्यम्, अपदान्तकार्यं, मणत्वम्, अष्टमाध्यायस्य चतुर्थे पादे वर्तते षत्वं, रामेषु इति भवति तत् षत्वम्। अष्टमाध्यायस्य तृतीये पादे वर्तते भृत्वविसर्गौ इति सर्वाणि कार्याणि त्रिपाद्यां वर्तन्ते। इयं सुबन्तप्रक्रियायाः अयं सुबन्तप्रक्रियायाः सोपानानां क्रमः वर्तते। तत्र अद्यतनवर्गे अस्माभिः वर्णकार्यस्य अध्ययनं करणीयं। श्वस्तनवर्गे अस्माभिः त्रिपादिकार्याणाम् अध्ययनं करणीयं। सो दैट इज क्लास नंबर 43 एंड 44। अग्रिमसप्ताहात् आरभ्य अवशिष्टेषु सर्वेषु अपि वर्गेषु अङ्गकार्यस्य तथा च सुप्रत्ययानाम् आदेशाः, एते आदेशाः अपि अङ्गकार्यस्य सोपाने एव उक्ताः सन्ति। अतः एतत् सर्वं मिलित्वा अङ्गकार्यम् एव। अङ्गकार्यस्य पृथक् पृथक् रूपेण अस्माभिः अध्ययनं करणीयम्। So if you see the list of sutras, all the sutras have been populated. You can clearly see the classes have also been clearly defined. अद्य अस्माभिः वर्णकार्याणाम् अध्ययनं करिष्यते। अग्रिमवर्गे त्रिपादिकार्याणि सन्ति। तदनन्तरं नदीसंज्ञा, घीसंज्ञा इत्येतेषाम् अध्ययनमस्ति। तदनन्तरं सर्वनामस्थानकार्याणि, एतदपि अङ्गकार्ये अन्यतमं कार्यं। तदनन्तरं सुबन्तप्रक्रियायां प्रत्ययादेशाः, तदनन्तरं सुबन्तप्रक्रियायां भकार्याणि, अन्ते च अवशिष्टानि सर्वाणि अङ्गकार्याणि इति क्रमेण अस्माभिः प्रत्येकं वर्गे एकम् एकं सोपानं स्वीकृत्य तस्य अध्ययनं करिष्यते। अतः अत्र अग्रे गच्छामः। अद्यतनविषयः अस्ति वर्णकार्यं। परन्तु तस्मात् पूर्वं, विषयस्य प्रारम्भात् पूर्वं, पूर्वस्मिन् वर्गे भसंज्ञा तथा पदसंज्ञा इत्येतेषां विषये अस्माभिः यत्किमपि अधीतं तस्य किञ्चित् पुनरेकवारं स्मारणं कारयामि। यतोहि अस्माकं गणे अस्मिन् विषये काचित् चर्चा अपि जाता। तत्र केषाञ्चन छात्राणां मनसि अस्य विषयस्य सन्दर्भेण स्पष्टता नासीत् इति मया अवगतम्। अतः पुनरेकवारं किञ्चित् वदामि। तत्र मुख्यरूपेण संज्ञाद्वयम् अस्ति, पदसंज्ञा तथा च भसंज्ञा। अष्टाध्यायीं पश्यामश्चेत् प्रथमाध्यायस्य चतुर्थे पादे सुप्तिङन्तं पदम् इति सूत्रं तु सुप्रसिद्धमेव। अनेन सूत्रेण पदसंज्ञा विधीयते। सुबन्तस्य तिङन्तस्य च पदसंज्ञा इत्युक्ते सः शब्दः यः वाक्ये तादृशं प्रयोक्तुं शक्यः, तस्य अत्र पदम् इति संज्ञा अस्माभिः दीयते। सः च पदसंज्ञकः शब्दः सुबन्तः भवेत्, नो चेत् तिङन्तः भवेत् इति अत्र अस्य सूत्रस्य आशयः। इयं पदसंज्ञा तु अस्माभिः प्रागेव अधीता अस्ति। परन्तु अस्मिन् एव प्रकरणे अत्र क्रमेण पश्यामः, सुप्तिङन्तं पदं नः क्ये सिति च तथा च स्वादिष्व सर्वनामस्थाने इत्येतैः चतुर्भिः सूत्रैः पदम् इति संज्ञा विशिष्टानां शब्दानां कृते उक्ता अस्ति। तत्र सुप्तिङन्तं पदम् इत्यनेन उक्ता पदसंज्ञा तु सुबन्तस्य तिङन्तस्य च कृते अस्ति, तत्तु सुस्पष्टमेव। परन्तु तदनन्तरं न क्ये स्थिति च तथा च स्वादिष्व सर्वनामस्थाने इत्येतानि इतोपि त्रीणि सूत्राणि तत्र वर्तन्ते।
तत्र नक्य इति सूत्रं त्यजामः, स्थिति च इति सूत्रमपि त्यजामः। स्वादिष्व सर्वनामस्थाने इति यत् सूत्रमस्ति तस्य किञ्चित् अर्थं पश्यामः। स्वादिष्व सर्वनामस्थाने इति सूत्रेण किमुच्यते? असर्वनामस्थानसंज्ञके स्वादि प्रत्यये परे। स्वादि इत्युक्ते सु इत्यस्मात् आरभ्य पंचमाध्यायस्य समाप्तिपर्यन्तं पाठिताः प्रत्ययाः। प्रातिपदिकेभ्यः विहिताः ये प्रत्ययाः ते सर्वे चतुर्थाध्याये पंचमाध्याये च उक्ताः सन्ति। तत्र चतुर्थाध्यायस्य प्रथमः प्रत्ययः सु इति स्वौजसमौट् इति सूत्रे, अनन्तरं च पंचमाध्यायस्य चतुर्थपादस्य अन्ते पाठितः अन्तिमः प्रत्ययः तद्धितसंज्ञकप्रत्ययः अस्ति। अयं कप इति प्रत्ययः। अस्मात् सु इति प्रत्ययात् आरभ्य कप इति प्रत्ययं यावत् इत्युक्ते तत्र के प्रत्ययाः वर्तन्ते? सु औजस् इत्यनेन उक्ताः सुप् प्रत्ययाः वर्तन्ते। तदनन्तरं स्त्री प्रत्ययाः सन्ति, तदनन्तरं तद्धित प्रत्ययाः सन्ति। एतेषु सर्वेषु प्रत्ययेषु परेषु अत्र प्रकृतेः पदसंज्ञा दत्ता अस्ति। केन प्रकारेण दत्ता अस्ति? असर्वनामस्थानसंज्ञके स्वादिप्रत्यये परे इत्युक्ते यः स्वादिप्रत्ययः सर्वनामस्थान टाइपिंग मिस्टेक, यः स्वादिप्रत्ययः सर्वनामस्थानसंज्ञकः नास्ति तस्मिन् प्रत्यये परे प्रातिपदिकस्य पदम् इति संज्ञा भवति। इदानीं कः प्रत्ययः सर्वनामस्थानसंज्ञकः? सु औ जस् अम् औट् इति पञ्चप्रत्ययाः पुल्लिङ्गे स्त्रीलिङ्गे, नो चेत् जस तथा शस एतयोः कृतः शि इति आदेशः नपुंसकलिङ्गे। इत्युक्ते यः कोऽपि प्रत्ययः सर्वनामस्थानसंज्ञकः सः सु औ जस् इत्येतेभ्यः एकविंशतिप्रत्ययेभ्यः एव अन्यतमः अस्ति। इत्युक्ते ये सुप् प्रत्ययाः तेषु एव सर्वनामस्थानसंज्ञकप्रत्ययाः विद्यन्ते। स्त्री प्रत्ययेषु सर्वनामस्थानसंज्ञकप्रत्ययाः न सन्ति। तद्धितप्रत्ययेषु अपि सर्वनामस्थानसंज्ञकप्रत्ययाः न सन्ति। अतः पदसंज्ञा अनेन सूत्रेण या पदसंज्ञा उक्ता अस्ति सा स्त्री प्रत्ययानां सन्दर्भेण तथा च तद्धित प्रत्ययानां सन्दर्भेण सर्वत्र वर्तते। परन्तु सुप् प्रत्ययानां इति सु औजस् इत्येतेषाम् एकविंशतिः प्रत्ययानां सन्दर्भेण तु असर्वनामस्थानसंज्ञके परे प्रकृतेः पदसंज्ञा भवति। इदम् औत्सर्गिकं सूत्रम् अस्ति। इत्युक्ते औत्सर्गिकरूपेण अत्र सु इत्यादिषु असर्वनामस्थानसंज्ञकेषु प्रत्ययेषु परेषु प्रकृतेः पदसंज्ञा भवति। अस्य बाधकत्वेन विशिष्टप्रकारकः प्रत्ययः अग्रे अस्ति चेत् प्रकृतेः भ इति संज्ञा भवति। इयं भ संज्ञा पदसंज्ञां बाधते। कीदृशः प्रत्ययः अस्ति चेत् भसंज्ञा भवति इति चेत् यकारादि प्रत्ययः अस्ति तथा च अजादिः प्रत्ययः अस्ति तर्हि प्रकृतेः, we are talking about the samnya of the prakriti alone, that is the प्रातिपदिकम्, प्रातिपदिकस्य भसंज्ञा भवति। अतः अत्र यचिभम् इति सूत्रस्य कः अर्थः? यः स्वादि प्रत्ययः अजादि उत यकारादिः अस्ति तथा च सर्वनामस्थानसंज्ञकः नास्ति तस्मिन् प्रत्यये परे प्रातिपदिकस्य भ इति संज्ञा भवति। इयं भ इति संज्ञा अग्रे पदसंज्ञां बाधते। अत्र अस्ति इयं भ संज्ञा पदसंज्ञायाः बाधं करोति। एकस्मिन् समये एका एव संज्ञा, यदि भ संज्ञा संभवति तर्हि भ संज्ञा इत्युक्ते प्रातिपदिकात् अनन्तरं यकारादि प्रत्ययः अस्ति यथा यय इति, नो चेत् अजादिः प्रत्ययः अस्ति यथा अण इति, तर्हि प्रातिपदिकस्य भ संज्ञा भवति। यदि प्रातिपदिकस्य भ संज्ञा न भवति तर्हि प्रातिपदिकस्य पद संज्ञा भवति। एतत् सर्वम् असर्वनामस्थानसंज्ञक प्रत्ययानां सन्दर्भेण एव वक्तव्यम्। अतः अत्र अस्माभिः तदेव तस्य पूर्वस्मिन् वर्गे अस्माभिः अधीतम् आसीत्। एकवारं सूत्राणाम् अपि अध्ययनं यत् पूर्वस्मिन् वर्गे अवशिष्टं तत् कारयामि। तत् स्वादिष्व सर्वनामस्थाने इत्यत्र सु इत्यस्मात् आरभ्य पंचमाध्यायस्य समाप्तिं यावत् इत्युक्ते कप इति अन्तिमः प्रत्ययः उरः प्रभृतिभ्यः कप
कप् प्रत्ययं यावत् सर्वेषु प्रत्ययेषु परेषु कीदृशेषु सर्वनामस्थान भिन्न प्रत्ययेषु परेषु प्रकृतेः पदसंज्ञा भवति। अत्र अयम् उत्सर्गः प्रकृतसूत्रेण सर्वेषु असर्वनामस्थानप्रत्ययेषु परेषु पदसंज्ञा उक्ता अस्ति, परन्तु यकारादिप्रत्यये परे अजादिप्रत्यये च परे यचिभम् इति अग्रिमसूत्रेण भसंज्ञा विधीयते। इयं भसंज्ञा पदसंज्ञां बाधते। अतः राजन् प्लस टा इत्यत्र टकारस्य इत्संज्ञायां कृतायाम् आ इति अवशिष्यते। आ इति अजादि प्रत्ययः, अतः राजन् इत्यस्य अत्र पदसंज्ञां बाधित्वा भसंज्ञा विधीयते। तदेव अग्रिमं सूत्रमस्ति यचीभम् इति। यकारादिषु अजादिषु च कप्रत्ययावधिषु स्वादिषु असर्वनामस्थानेषु परतः पूर्वं भसंज्ञं स्यात्। अतः सु इत्यस्मात् आरभ्य पंचमाध्यायस्य समाप्तिं यावद् विद्यमानेषु यकारादिषु अजादिषु सर्वनामस्थानभिन्नप्रत्ययेषु परेषु प्रकृतेः भसंज्ञा भवति। राजन् प्लस टा इत्यत्र राजन् इत्यस्य भसंज्ञा भवति। इयं भसंज्ञा पदसंज्ञां नित्यं बाधते। अतः इदं पदसंज्ञा तथा च भसंज्ञा एतयोः मध्ये विद्यमानः अयं यः भेदः अस्ति सः सम्यक् रूपेण सर्वैः इदानीम् अवगतः स्यात्। अत्र पदसंज्ञायाः भसंज्ञायाः सन्दर्भेण प्रश्नाः सन्ति चेत् अवश्यं पृच्छन्तु, नो चेत् अग्रे अद्यतनपाठस्य अध्ययनं प्रारभामहे। No questions. Hopefully it should now be clear. अद्यतनं पाठं प्रारभामहे। तत्र अस्माभिः पूर्वस्मिन् यत्र सोपानानाम् आवली दृष्टा तत्र अङ्गकार्यं तथा वर्णकार्यम् इति कार्यद्वयम् अस्माभिः उक्तं। तत्र अङ्गकार्यं तथा वर्णकार्यम् एतयोः विषये आदौ किञ्चित् भेदं विस्तरेण वदामि। तत्र अङ्गकार्यम् इति किम् इति चेत् आदौ प्रत्यये परे यस्मात् प्रत्ययविधिस्तदादिप्रत्ययेऽङ्गम् इति सूत्रेण अङ्गसंज्ञा विधीयते। प्रकृतेः अङ्गसंज्ञा भवति। प्रत्ययः आदौ तत्र विधीयते, तस्मिन् प्रत्यये परे प्रकृतेः अङ्गसंज्ञा भवति। अत्र एतादृशी अङ्गसंज्ञा यदा जायते तदा तत्र अष्टाध्याय्यां विशिष्टः अङ्गस्य इति अधिकारः पाठितः अस्ति। 6.4.1 अङ्गस्य इति बृहत् अधिकारः। अस्य अधिकारस्य समाप्तिः सप्तमाध्यायस्य अन्ते वर्तते। इत्युक्ते पञ्चसु पादेषु विद्यमानः 6.4, 7.1, 7.2, 7.3, 7.4 एतेषु पञ्चसु पादेषु यद् अयम् अङ्गाधिकारः वर्तते, अत्र विद्यमानैः सूत्रैः यत् कार्यम् उक्तं तद् अङ्गकार्यं नाम्ना ज्ञायते। इदम् अङ्गकार्यम् अङ्गस्य सन्दर्भेण भवति। अङ्गस्य सन्दर्भेण इत्युक्ते अङ्गपदार्थे एव कार्यं भवेत् इति नावश्यकम्। अङ्गपदार्थे अवश्यं भवितुमर्हति। यथा अङ्गस्य दीर्घः, अङ्गस्य गुणः, अङ्गस्य उपधालोपः। अनेन प्रकारेण अङ्गस्य सन्दर्भेण इत्युक्ते अङ्गपदार्थे अवश्यं कार्यं सम्भवति, परन्तु अङ्गस्य सन्दर्भेण इत्युक्ते अङ्गस्य उपस्थितौ प्रत्यये यद् कार्यं जायते तदपि अङ्गकार्यम् एव। यथा अङ्गात् परस्य प्रत्ययस्य कश्चन आगमः तत्र 7.1 7.2 मध्ये उक्तः अस्ति, सः अपि अङ्गकार्यरूपेण एव स्वीक्रियते। अतः अङ्गस्य सन्दर्भेण इत्युक्ते अङ्गे स्वस्मिन् परिवर्तनं भवति, नो चेत् अङ्गात् परस्य प्रत्ययस्य किञ्चित् कार्यं जायते। इदमस्ति अङ्गकार्यम्। अपरमस्ति वर्णकार्यम्। अस्माभिः सन्धिप्रकरणे वर्णकार्यं विस्तरेण अधीतं। तत्र 6.1 6.1.72 संहितायाम् इत्यत्र अङ्गकार्यस्य इत्यत्र वर्णकार्यस्य सूत्राणि उक्तानि वर्तन्ते। इदं कार्यं केवलं वर्णानां सन्दर्भेण भवति। तत्र अङ्गसंज्ञा आवश्यकी। यथा इको यणचि इत्यनेन इक् वर्णस्य अच्वर्णे परे यणादेशः भवति। सः इक् वर्णः अङ्गस्य अस्ति, प्रातिपदिकस्य अस्ति, धातोः अस्ति, प्रकृतेः अस्ति, प्रत्ययस्य अस्ति, तत्र चिन्तनं तादृशं नावश्यकम्। केवलम् इक् वर्णः अस्ति, तस्य तत्र यण् आदेशः भवति इत्येव अयं नियमः। एतादृशं केवलं वर्णस्य सन्दर्भेण जायमानं यत् कार्यं तद् वर्णकार्यम् अस्ति। अनेन प्रकारेण अङ्गकार्यस्य कृते अङ्गम् इति संज्ञा आवश्यकी, वर्णकार्यस्य कृते तादृशी संज्ञा नावश्यकी।
इदानीं विशेषरूपेण किम् अस्माभिः ज्ञेयमिति चेत् सुबन्तप्रक्रियायां बहुषु स्थलेषु एकस्मिन् एव सोपाने एकम् अङ्गकार्यम् एकं वर्णकार्यं च युगपत् प्राप्नुतः. In maximum cases you will see this, there will be one angakaryam and there will be one varnakaryam conflicting with each other. अस्यां स्थितौ परत्वात् विप्रतिषेधे परं कार्यं परत्वात् नित्यम् अङ्गकार्यम् एव करणीयम्. किमर्थमिति चेत् वर्णकार्यं 6.1 मध्ये अस्ति, अङ्गकार्यं तु 6.4 इत्यतः अग्रे वर्तते. कानिचन उदाहरणानि दर्शयामि. मुनि प्लस जस प्रथमा बहुवचनस्य प्रक्रियायाम् इत्संज्ञालोपे कृते मुनि प्लस अस् इति स्थिते इको यणचि इत्यनेन अवश्यं यणादेशः प्राप्नोति. मुनि प्लस अस मुन्यस् अनेन प्रकारेण यणादेशः प्राप्नोति. परन्तु तस्मिन्नेव समये अङ्गाधिकारे विद्यमानं ह्रस्वस्य गुणः इति एकं सूत्रमपि तत्र प्रवर्तते. तेन अङ्गस्य गुणः सम्भवति. इकारस्य गुणः, मुनि इत्यस्य इकारस्य गुणः एकारः इत्यनेन रूपेण अङ्गस्य गुणः सम्भवति. अत्र किं भवति? अत्र इको एणचिति वर्णकार्यं 6.1 इत्यत्र, ह्रस्वस्य गुणः इति अङ्गकार्यं 7.3 इत्यत्र, परत्वात् अङ्गकार्यम् इत्युक्ते ह्रस्वस्य गुणः एव प्रवर्तते. अतः मुनि प्लस अस इत्यत्र यणादेशः न कर्तव्यः, अपि तु अङ्गकार्यं कृत्वा गुणे कृते मुने प्लस अस इति एव अग्रे प्रक्रियायां लेखनीयम्. अन्यदेकम् उदाहरणं, वारी प्लस अम. वारी इति इकारान्त नपुंसकलिङ्गशब्दः, तस्य द्वितीया एकवचनं. वारी प्लस अम इत्यत्र अमिपूर्वः इति वर्णकार्यम् एकमस्ति. अस्माभिः सन्धिप्रकरणे तद् न पठितम्, अद्य एव पठामः. परन्तु अमिपूर्वः 6.1 इत्यत्र एकं वर्णकार्यं विद्यते. अमिपूर्वः इत्यनेन इकार अकारयोः, वारी इत्यस्य इकारः, अम् इत्यस्य अकारः, इकार अकारयोः पूर्वरूप एकादेशः इत्युक्ते इकार अकारयोः इकारः एकादेशरूपेण विधीयते. तस्मिन्नेव समये अतोम् इति 7.1 इत्यत्र विद्यमानम् एकम् अङ्गकार्यमस्ति. अनेन अङ्गकार्येण अम् प्रत्ययस्य लुक् इत्युक्ते लोपः अपि सम्भवति. अतः अत्र अमिपूर्वः इत्यनेन एकादेशः तथा च अतोम् इत्यनेन प्रत्ययस्य लुक् भवति. अस्यां स्थितौ परत्वात् पुनरेकवारम् अतोम् इत्यनेन प्रत्ययस्य लुक् करणीयः. वारी प्लस अम प्रत्ययस्य लुकि कृते वारि इति अन्तिमं रूपं सिद्ध्यति. वारि वारिणि वारिणि वारि वारिणि वारिणि, तद् वारि इति रूपम् अत्र सिद्ध्यति. अनेन प्रकारेण प्रत्येकस्मिन् सोपाने प्रायेण वर्णकार्यं तथा अङ्गकार्यम् एतयोः मध्ये कश्चन कान्फ्लिक्ट् जायते. तादृशे कान्फ्लिक्ट् यत्र सम्भवति तत्र नित्यम् अङ्गकार्यस्य एव प्रयोगः करणीयः. विप्रतिषेधे परं कार्यम् इति सूत्रेण यत् परं वर्तते, षष्ठाध्यायस्य चतुर्थे पादे अग्रे वा वर्तते, तस्य अङ्गकार्यस्य एव अत्र प्रयोगः करणीयः. सुबन्तप्रक्रियायाः लेखनं कथं करणीयं तस्य उदाहरणं ददामि. प्रायेण सर्वैः इदं ज्ञायते. भवद्भिः तत्र अस्माकम् अभ्यासपुस्तकस्य लेखनं प्रारब्धं कृतम्. अतः इदं सर्वं केवलं रिविजन् पुनरावर्तनार्थम् एव स्वीकरोतु. अतः पयस् इति तत्र मूलं प्रातिपदिकं. तत्र आदौ प्रातिपदिकसंज्ञा कथं भवति, सो दैट्स् द फर्स्ट स्टेप. अर्थवत्वात् अर्थवदधातुर्प्रत्ययः प्रातिपदिकम् इति प्रातिपदिकसंज्ञा. तदनन्तरं द्वितीया बहुवचनस्य विवक्षायां स्वौजस् इति शस् प्रत्ययः, जस् शसोः श्री इति शस् प्रत्ययस्य श्री आदेशः. सो ऐ एम शोइंग ईच स्टेप. प्रातिपदिकस्य विधानमिति प्रथमं सोपानं, तदनन्तरं प्रत्ययविधानमिति द्वितीयं सोपानं, तदनन्तरं प्रत्ययस्य आदेशः इति तृतीयं सोपानं, तदनन्तरं तस्मात् इत्संज्ञालोपः क्रियते. तदनन्तरम् अङ्गस्य कार्यं भवति. 7.172 अङ्गस्य कार्यं भवति. नुमागमः भवति पयस् प्लस् नुम् प्लस् स. तदनन्तरं मकारस्य इत्संज्ञालोप. अन्यदेकम् अङ्गस्य कार्यमस्ति सान्तमहतसंयोगस्य यकारस्य यकारोत्तरस्य अकारस्य दीर्घे कृते आकारः भवति. तदनन्तरं वर्णकार्यमत्र नास्ति, त्रिपादिकार्यमस्ति. नष्टापदान्तस्य झलि इत्यनेन पयांसि इति सिद्ध्यति. So this prakriya is, I am not teaching the prakriya over here. I am just showing you how the steps are being executed. The steps have to be followed exactly in the way I taught. There must be pratipadika samnya in the beginning. You can skip that because this is trivial.
देर इज अ पद देर इज अ प्रत्यय विधानम, दैट्स द द्वितीय सोपान, तदपि न लिख्यते चेत् तत्र विशेषः दोषः न जायते, परन्तु तस्मात् अग्रे सर्वम् अवश्यं लेखनीयम्। इत्युक्ते तृतीयं सोपानमस्ति प्रत्ययस्य आदेशः, यत्र यत्र इत्संज्ञा सम्भवति तत्र तत्र तस्य लोपः करणीयः। तदनन्तरम् अङ्गकार्यं यत्किमपि सम्भवति, बहूनि अङ्गकार्याणि एकस्मादनन्तरम् एकं तस्मादनन्तरम् एकम् इति क्रमेण भवितुम् अर्हन्ति। तदनन्तरं वर्णकार्यमस्ति चेत् तत् करणीयं, तदनन्तरं त्रिपादिकार्यं करणीयम्। अनेन एव क्रमेण प्रक्रिया नित्यं लेखनीया। एनी क्वेश्चन्स सो फार? अग्रे गच्छामः। तत्र सुबन्तप्रक्रियायां वर्णकार्याणाम् अद्य अस्माभिः अध्ययनं करिष्यते। एतानि सर्वाणि अपि वर्णकार्याणि तत्र एव सन्ति यत्र सन्धिप्रकरणे अच् सन्धिप्रकरणस्य सूत्राणि अस्माभिः अधीतानि। इत्युक्ते 6172 संहितायाम् इति यः अधिकारः अस्ति, अस्मिन् अधिकारे एव एतानि सर्वाणि वर्णकार्याणि विद्यन्ते। लेट्स् टेक अ क्विक रिव्यू। सो संहितायाम् इत्यनन्तरं छे च इति सूत्रमस्ति अस्माभिः अधीतं, दीर्घात् इति अधीतं, पदान्ताद् वा इति अधीतं, इको यणचि एचो यवायवः इति सूत्राणि अधीतानि। एकः पूर्वपरयोः इत्यस्मिन् अधिकारे आद्गुणः वृद्धिरेचि इत्येतद्युत्सु इत्येतानि सूत्राणि अधीतानि। देयर इज दिस नेक्स्ट वन आटश्च, इदं सूत्रम् अस्माभिः इदानीम् अद्य अधीयमानं वर्तते। सुबन्तप्रकरणे अस्य प्रयोगः भवति। तदनन्तरम् अग्रे अतो गुणे इति सूत्रमस्ति, तस्यापि अस्माभिः अद्य अध्ययनं करणीयम्। इदमपि अत्र सुबन्तप्रकरणे आवश्यकमस्ति। तदनन्तरम् अकस्तवर्णे दीर्घ इति अस्माभिः पूर्वमेव अधीतं। तस्मादनन्तरं विद्यमानानि सूत्राणि, प्रथमयोः पूर्वसवर्णः तस्माच्छसो नपुंसि नादीचि दीर्घाज्यसि च अमि पूर्वः ङसि ङसोश्च, एतानि सर्वाणि अपि सूत्राणि अत्र सुबन्तप्रक्रियायाम् आवश्यकानि सन्ति। तानि अस्माभिः अद्य अध्येतव्यानि वर्तन्ते। सो लेट अस टेक अ क्विक ओवरव्यू। सुबंत प्रक्रियायाम् आवश्यकानि सर्वाणि अपि वर्णकार्याणि संहितायाम् अस्मिन् अधिकारे पाठितानि सन्ति। तत्र मुख्यरूपेण द्विप्रकारकाणि कार्याणि, पूर्वादेश एंड एकादेश। वी हैव ऑलरेडी सीन दिस। सो पूर्वादेशः इको यणचि इति सूत्रेण पूर्वादेशः, एचो यवायावः इति सूत्रेण अपि पूर्वादेशः। एकादेशाः गुण एकादेश आद्गुण इति सूत्रेण, वृद्धि एकादेशः वृद्धिरेचि इति सूत्रेण, एत्येधत्यूट्सु इति सूत्रेण, तथा च आटश्च इति नूतनं सूत्रं, तेन अपि वृद्धि एकादेशः विधीयते। तदनन्तरं सवर्णदीर्घ एकादेशः अकस्सवर्णे दीर्घ इति सूत्रेण सवर्णदीर्घ एकादेशः भवति। तदनन्तरं पूर्वरूप एकादेशः, पूर्वरूपस्य अस्माभिः एङ्गः पदान्तादति इति सूत्रं दृष्टं, परन्तु तस्य सूत्रस्य अत्र सुबन्तप्रकरणे प्रयोगः न भवति। सुबन्तप्रकरणे पूर्वरूप एकादेशस्य अमिपूर्वः तथा च ङसि ङसोश्च। Let's go to that list over here. You have amipurva. All these sutras will be together. So you see, you have amipurva, ngasi ngasosha. So we have seen eng of padantadati. That's not needed for subanta prakriya. We will learn amipurva तथा च ngasi ngasosha iti पूर्वा इति पूर्वरूप एकादेशस्य। तदनन्तरं पूर्वसवर्ण दीर्घ एकादेश इति कश्चन एकादेशः वर्तते, मया अद्य विस्तरेण वक्ष्यते। तत्र प्रथमयोः पूर्वसवर्णात् तस्माच्छसो न पूंसि, तस्य निषेधद्वयमस्ति, नादीचि दीर्घाज्यसि च। तथा च अनन्तरं पररूप एकादेशः, अस्माभिः एङ्गी पररूपम् इति पररूप एकादेशस्य सूत्रं दृष्टं। वेयर इज दैट लिस्ट? अस्माभिः एङ्गीपररूपम् इति सूत्रं दृष्टमस्ति। तदनन्तरम् एव तद् एङ्गीपररूपम् इति सूत्रं तु अत्र सुबन्तप्रकरणे न प्रयुज्यते, परन्तु तत्र तस्मिन्नेव प्रकरणे विद्यमानम् अतो गुणे इति पररूप एकादेशस्य सूत्रम् अत्र अस्माभिः अध्येतव्यम्। So whatever sutras are written in bold, स्थूल रूपेण यानि सूत्राणि निर्दिष्टानि सन्ति, तानि अस्माभिः अद्य नूतन रूपेण पठितव्यानि। यानि तु तादृशम् एव लिखितानि सन्ति नॉर्मल फॉन्ट मध्ये, तानि अस्माभिः पूर्वस्मिन् एव प्रकरणे अधीतानि। केवलं तेषाम् उदाहरणानि अत्र पश्यामः। So let's start with the things that we already know. सुबन्त प्रक्रियायां यण संधि कुत्र भवति, अयादि संधि कुत्र भवति। सो इको यणचि इत्यस्य उदाहरणं, नदी इति शब्दस्य प्रथमाद्विवचनं द्वितीयाद्विवचनं नदी प्लस औ यणादेशे कृते नद्यौ। पितृ इति शब्दस्य चतुर्थी एकवचनं पितृ प्लस ङे, पितृ प्लस ए यणादेशे कृते कृते पित्रे इति भवति। एवमेव मात्रे धात्रे इति अपि भवति। The Rukaranta words are not in the syllabus. अस्माकं
ततेः शब्दानां या आवली वर्तते तत्र ऋकारान्त शब्दाः न सन्ति. So we will not study pitru, matru, bhatru, bhratru, dhatru, jamatru and so on in the syllabus. But as an example, I am showing over here. तदनन्तरं मुनि शब्दस्य षष्ठी द्विवचने मुनि प्लस ओस् इत्यत्र यणादेशे कृते मुन्योस् मुन्योः इति रूपं सिद्ध्यति. एचो यवायावः इति सूत्रस्य प्रयोगः राम प्लस ओस् राम शब्दस्य षष्ठी द्विवचने रामे प्लस ओस् इति ओसि च इति सूत्रेण इति अङ्गकार्यस्य सूत्रमस्ति. ओसि च इति सूत्रेण आदौ एकारादेशः भवति. सो दिस् एकारादेश वी हैव नॉट येट लर्न्ड. परन्तु राम प्लस ओस् इत्यत्र ओसि च इति सूत्रेण एकारादेशे कृते रामे प्लस ओस् अग्रे एचो यवायावः इत्यनेन रामयोः इति अग्रे सिद्ध्यति. एवमेव माला प्लस ओस् इत्यत्र माले प्लस ओस् इति अङ्गकार्यस्य सोपाने परिवर्तनं भवति. तदनन्तरम् ए प्लस ओ अयादेशे कृते मालयोः इति रूपं भवति. मुनि शब्दस्य प्रथमा बहुवचनं मुनि प्लस जस इत्यत्र जसि च इति मुनि शब्दस्य गुणे कृते मुने प्लस अस अयादेशे कृते रूपं सिद्ध्यति. एवमेव साधु शब्दस्य चतुर्थी एकवचने साधो इति अंगादेशे अंगकार्येण परिवर्तने कृते साधो प्लस ए साधवे इति रूपं सिद्ध्यति. नौ नौका नौ इति शब्दः तत्र प्रथमाद्विवचनस्य औ प्रत्यये परे नौ प्लस औ अयादेशेन नावौ इति रूपं सिद्ध्यति. So see, just by learning the Varnakaryam, the Sandhi Prakaranam across the 10 classes, we are equipped to do so many prakriyas at the moment. गुणस्य उदाहरणं पश्यामः. राम शब्दस्य सप्तमी एकवचने राम प्लस नी इत्यत्र इत्संज्ञालोपे कृते राम प्लस ई गुणैकादेशे कृते रामे इति सिद्ध्यति. माला प्लस औ इत्यत्र औ इति प्रत्ययस्य शी इति कश्चन आदेशः भवति. सो प्रत्यादेशः सोपानं नंबर 3. सो औ इति प्रत्ययस्य शी आदेशः भवति. इत्संज्ञालोपे कृते माला प्लस ई गुणैकादेशे माले इति सिद्ध्यति. वृद्धिरेचि सूत्र से उदाहरणानि राम प्लस औ वृद्धिरेचि रामौ. हा हा देयर इज दिस वर्ड टुडे फॉर कंप्लीशन. हा हा इति आकारांत पुल्लिंग शब्दः गंधर्वस्य कस्यचित् नाम इदं. हा हा इति शब्दस्य चतुर्थी एकवचने हा हा प्लस ङे इत्यत्र हा हा प्लस ए इति कृते वृद्धिरेचि इति हा है इति वृद्ध्येकादेशं कृत्वा सिद्ध्यति. एत्येधत्यूट्सु अत्र एति तथा एधति इति तु तिङन्त प्रक्रियायां प्रयुज्यते उपसर्गः तथा धातु एतयोः योजनसमये. परन्तु ऊट् इति विशेषरूपेण यः आदेशः अस्ति सः अत्र सुबन्तप्रकरणस्य सन्दर्भेण उदाह्रियते. यथा विश्ववाह द वन हु कैरीज द एंटायर वर्ल्ड बेसिकली द जगन्य जगच्चालकः. सो विश्ववाह इत्यस्य तृतीया एकवचने टा इति प्रत्यये कृते विश्ववाह प्लस आ इत्यत्र विशिष्टम अंगकार्यं वर्णकार्यं च कृत्वा विश्व प्लस ऊह इति एका स्थितिः भवति. So you don't need to worry about what these karyas are doing. This is actually a bha karya. We'll learn it in the class on the bha karyas. So vishwa plus uha iti jate. Now this must look familiar because we have studied this in ete dhatyutsu. Vishwa plus uha ityatra akar ukarayoho वृद्धिं कृत्वा विश्वऊहा इति सिद्ध्यति. अकस्सवर्णे दीर्घः राम प्लस ङसि पंचमी एकवचनस्य प्रत्ययः ङसि इत्यस्य आत् इति आदेशः भवति. राम प्लस आत् अकस्सवर्णे दीर्घे कृते रामात् इति भवति. माला प्लस जस प्रथमा बहुवचनस्य प्रत्ययः इत्संज्ञालोपे कृते माला प्लस अस अकस्सवर्णे दीर्घा इति सवर्ण दीर्घे कृते मालास मालाः. So just by using the sutras that you have already learned, there is a significant chunk of work that you can already do. You will see in the homeworks today that lot of words, 3 words are going to be derived, you are going to derive fully today. You will be able to derive them purely using the sutras that you have already learned and the sutras that you will learn today. So this completes the discussion of what we already know. इदानीम् अद्य नूतनरूपेण येषां सूत्राणाम् अध्ययनं कुर्मः तस्मिन् सन्दर्भे प्रारम्भं करिष्यामहे. So the first sutram that I want to discuss is this sutram आटश्च 6190 आटश्च. अस्य सूत्रस्य सन्दर्भेण किञ्चित् अत्र अवगन्तव्यमस्ति. सुबन्तप्रक्रियायां तिङन्तप्रक्रियायां च केषुचित् स्थलेषु आट इति आगमः भवति. देयर इज अ स्पेशल आगम कॉल्ड आट इज गिवन. आट आगमे कृते
टकारस्य तु इत्संज्ञा लोपः भवति, टकारः तु आद्यन्तौ टकितौ इत्युक्ते आद्यवयवरूपेण अयम् आगमः भवेत् इति ज्ञापयितुं स्थापितः अस्ति। टकारस्य इत्संज्ञा लोपे कृते आ इति अवशिष्यते। अस्मात् आ इत्यस्मादनन्तरं यः कोऽपि स्वरः वर्तते, इफ् देर् इस् अ स्वर इमीडियेट्ली आफ्टर् दैट् आट्, देन् तस्य आकारस्य तस्य स्वरस्य च एकत्र रूपेण वृद्धि एकादेशः भवति. So if there is a swara called E in front of A, you would normally expect A plus E to give a guna ekadesha A, but that's not how it works. At iti agamasti. This is not a normal akara. It is not the upasarga akara. At iti agamasti. अस्य आट आगमस्य अग्रे विद्यमानेन स्वरेण सह यथा इकारेण सह वृद्धि एकादेशः. सो आ प्लस ई बिकम्स ऐ, वृद्धि एकादेशः भवति. इदमेव आटस्य इति सूत्रस्य विवरणम्. अतः आट आगमे कृते अस्य आकारस्य तदनन्तरं विद्यमानेन स्वरेण सह आटस्य इति वृद्धि एकादेशः भवति. All the most important examples of आटश्च सूत्रम are in the तिङन्त प्रकरणम्. अत्र सुबन्त प्रकरणे आटश्च इति सूत्रस्य बहु न्यूनानि उदाहरणानि सन्ति. तेषु उदाहरणेषु अपि आटश्च इति सूत्रं विना अन्येन सूत्रेण अपि साधुरूपं सिद्ध्यति. So the real power of आटश्च is not in the सुबन्त प्रकरणम्, it is in the तिङन्त प्रकरणम्. परंतु सूत्रम अस्ति अतः प्रयोक्तव्यम्. The sutra is given, it is applicable, so you have to use it. अतः अत्र तस्य इदानीम् अस्माभिः अध्ययनं क्रियते. परन्तु आदौ कानिचन तिङन्तप्रक्रियायाः उदाहरणानि एव दर्शयामि. तत्र आट् इति आगमः लङ् लकारे लुङ् लकारे लृङ् लकारे च भवति. अतः ईक्ष इति धातोः लङ् लकारे अङ्गस्य आट् इति आगमे कृते आ प्लस ईक्ष प्लस त इत्यत्र आकार इकारयोः वृद्धि एकादेशे ऐकारः सिद्ध्यति. सो दैट इज द मिस्ट्री व्हाई ईक्ष धातोः लङ् लकारे ऐक्षत इति रूपं भवति. नॉर्मली अकारस्य आगमः भवति अपठत् अवन्दत अलभत, परन्तु अत्र ईक्ष इति धातोः सन्दर्भेण आट् आगमः भवति. आट् आगमे कृते आटश्च इति वृद्धि एकादेशे कृते ऐक्षत इति रूपं सिद्ध्यति. एवमेव लोट लकारस्य प्रक्रियायाम् उत्तम पुरुष एकवचने इत्युक्ते तिप्तजि सिप्तस्त मिप् वस्मस् on the parasmaipada side, and in the same way tatam jha tha sa tham dhvam id wahi mahing, so even on the atmanepadi side. So lot lakare उत्तम पुरुष एकवचनस्य प्रक्रियायाम् आत्मनेपदे इ इति यः प्रत्ययः अस्ति तस्य प्रत्ययस्य अपि आट् आगमः भवति. So in case of the previous example, it was the dhatu that was getting the art agama. In this next example, it is the e pratyaya that is getting the art agama. So chaksha iti dhatu. As chaksha is to speak. So chaksha plus art plus e iti lot lakarasya उत्तम पुरुष एकवचनस्य प्रत्ययः तत्र आट् इति आगम चक्ष प्लस आ प्लस ई पुनरेकवारम् आकार इकारयोः वृद्धि एकादेशे ऐकारः भवति. चक्ष प्लस ऐ गिविंग चक्षई. So vandai vandavahi vandamahi labhai labhavahi labhavi. That I comes because there is an at agama and there is that ikara sitting over there. So atra vruddhi ekadeshe aikarah siddhyati चक्षि इति रूपं सिद्ध्यति. अन्यदेकम् उदाहरणम् उष्र इति धातुः अस्ति. अस्य धातोः लुङ् लकारे अङ्गस्य आडागमे कृते आ प्लस उष् प्लस ईत इति प्रत्ययः तत्र आकार उकारयोः वृद्धि एकादेशे औकारः सिद्ध्यति. So how is a plus u au? Now you are able to compute. There is the ucharana sthana sadharme that you have to work out. So uddhi ekadeshe krute aukarah siddhyati. A plus u becomes aushit. अनेन प्रकारेण लङ् लकारस्य लुङ् लकारस्य प्रक्रियायां लोट् लकारस्य अपि प्रक्रियायाम् अत्र आडागमे कृते वृद्धि एकादेशः सम्भवति. What happens in सुबन्त प्रक्रिया? Let us see. सुबन्त प्रक्रियायां नदी इति शब्दः, नदी इत्युक्ते रिवर्, the word is going to be overloaded. नदी इति संज्ञा अपि एका अस्ति परन्तु सा भिन्ना.
अस्माकम् अभ्यासक्रमे नदी इत्युक्ते रिवर् इति दीर्घ इकारान्त शब्दः अपि अस्ति। तस्य नदी इति शब्दस्य अपि नदी इति संज्ञा भवति। So in fact the nadi samnya which we will learn in the next week is derived using the word called nadi. The simple the sequence of letters is used. But keep that aside. सुबन्त प्रक्रियायां नदी इति यः शब्दः रिवर् इत्यस्मिन् अर्थे तस्य चतुर्थी एकवचने नदी प्लस ए ङे प्रत्ययः ए इत्यत्र प्रत्ययस्य आडागमः भवति। सो नदी प्लस आ प्लस ए अस्यां स्थितौ आकार एकारयोः नाउ यू हैव आडागम सो आटश्च इति सूत्रेण आकार एकारयोः आटश्च इति वृद्धि एकादेशे न वृद्धि एकादेशे नदी प्लस ऐ एंड देन यणादेशे कृते नद्यै इति सिद्ध्यति। Now, obviously, one might say you can just use the normal Vruddhi Sandhi like Vruddhi Rechi on A plus A. So, अत्र यद्यपि वृद्धि रेचि इत्यनेन अपि उचितं रूपं सिद्ध्यति तथापि अत्र आटश्च इति सूत्रम् अस्ति अतः तस्य प्रयोगः अवश्यं करणीयः. So that's basically I was saying that the real strong examples of Atashcha Sutra are available in the Tinganta Prakaranam. In the Subanta Prakaranam, you will see the use of Atashcha in cases like Nadi plus A. So Nadi plus A plus A. तत्र नदी आ प्लस ए इत्यत्र आटश्च इति वृद्ध्येकादेशे कृते नदी प्लस ऐ इति भवति परन्तु आटश्च इति सूत्रं विना वृद्धिरेचि इत्यनेन अपि अवश्यम् उचितं रूपं सम्भवति तादृशं न करणीयम् आटश्च इति सूत्रम् अस्ति अतः तस्य प्रयोगः अवश्यं करणीयः सो दिस प्रिंसिपल इज कॉल्ड पर्जन्यवत लक्षण प्रवृत्तिः I don't know if I ever explained this but what this means parjanya means rain. So when there are dark clouds in the sky and when the rain falls, it will fall on everything that is on the land. So it might be a dry area, it might be a wet area, it might be a lake, it might be an ocean, it might be a river. It is not going to see that, oh, there is a river below, there is already water, why I am adding more water to it. That kind of thinking is not done by the rain. यत्र पर्जन्यः भवति सर्वत्र भवति तत्र शुष्कः प्रदेशः अस्ति चेदपि भवति आर्द्रः प्रदेशः अस्ति चेदपि भवति भूमिः अस्ति चेदपि भवति समुद्रः अस्ति चेदपि भवति सरित् अस्ति चेदपि भवति सर्वत्र भवति अतः पर्जन्यवत् तादृशम् एव लक्षण इत्युक्ते सूत्र प्रवृत्तिः इत्युक्ते प्रयोगः सूत्रस्य प्रयोगः पर्जन्यसदृशः भवेत् इत्युक्ते एकवारं तत्र कृष्णमेघाः अस्ति इत्युक्ते वर्षा भवति अनेनैव प्रकारेण एकवारं तत्र सूत्रस्य प्रयोगस्य अवकाशः वर्तते चेत् अवश्यं तत्र सूत्रं प्रयोक्तव्यमेव इति तत्र पर्जन्यवत् लक्षणप्रवृत्तिः इत्यस्य संक्षेपेण अर्थः अतः अत्र यद्यपि वृद्धिरेचि इत्यनेन उचितं रूपं सिद्ध्यति तथापि आटश्च इत्येव सूत्रम् अत्र प्रयोक्तव्यम्. So that is the आटश्च 6190 आटश्च आटः अचिपरे वृद्धि एकादेशः स्यात्. As I mentioned, I will not go spend time in padacheda anuvrutti adhikara and so on. It will be there in the slide. You have to study on your own. So सूत्रार्थः आट् आगमात् अच्वर्णे परे संहितायां पूर्वपरयोः एका वृद्धि एकादेशः भवति ऐक्षत नद्यै इति तत्र उदाहरणानि. Any questions so far? कुत्र कुत्र आटश्च इत्यस्य प्रवृत्तिः भवति इदानीमेव मया उक्तं यत्र यत्र आट् इति आगमः विधीयते तत्र तत्र आटश्च इति सूत्रस्य प्रवृत्तिः भवति. आट् आगमः कुत्र विधीयते तत्तु अङ्गकार्यस्य सोपाने पश्यामः परन्तु यत्र यत्र आट् आगमः विधीयते तत्र तत्र आटश्च इति सूत्रस्य प्रवृत्तिः भवति. नद्यै नद्याः नद्याः नद्यां 4.1 5.1 6.1 7.1 एवमेव मालायाः मालायां 7.1 तत्र आटश्च इति सूत्रस्य प्रवृत्तिः भवति. मालायाम् ऐ एम् कन्फ्यूस् नद्याम् इस् फॉर श्योर probably मालायाम् also. Let's try to confirm. Malayam is not there, right? Artist, but Nadyam is there. I got confused. Nadyam iti asti. Artash iti vruddhi ekadesha. Vruddhi ekadesha. I think I always write vruddhi ekadesha. I'll fix this in the prakriya.
So atashta iti nadi plus am. So usually nadyai, nadyaha, nadyaha, nadyam. In these cases, you will see atashta. We'll learn that when we'll talk about the अंगकार्य. रत्नाकर महोदय. खरी आचार्य नमस्ते. नमस्ते. आचार्य कैः सूत्रैः आट् आगमः विधीयते तदग्रिम हाँ, सप्ताह हाँ, अग्रिम पाठे पठिष्यामि अवश्यं. तदेव किल? सो कैः सूत्रैः आट् आगमः विधीयते तदग्रिमं सूत्रे अग्रिमे पाठे पश्यामः. इदानीं केवलम् आट् आगमे कृते किं भवति इति पश्यामः. अग्रे गच्छामः. पूर्वरूपम्. पूर्वरूपम् इत्युक्ते पूर्ववर्णः प्लस् परवर्णः इत्यतयोः मेलनेन पूर्ववर्णः एव आदेशरूपेण विधीयते. यथा एङ्गः पदान्तादति इति अस्माभिः, वेर इज दैट एंग ऑफ पदान्तादति. सो दिस इज द पूर्व रूप संधि. एक पूर्वपरयो इत्यनेन इत्यस्मिन् अधिकारे एंग ऑफ पदान्तादति इत्यनेन पूर्व रूप संधि भवति. दिस वी हैव ऑलरेडी सीन. एंग ऑफ पदान्तादति इज नॉट यूज्ड इन द सुबंत प्रक्रिया, बट इन द सेम सेक्शन देयर इज अमि पूर्वः एंड देयर इज ngसि ngसोश्च इत्येतयोः द्वयोः सूत्रयोः अस्माभिः अध्ययनं करणीयं. तत्र प्रथमं सूत्रमस्ति अमि पूर्वः. अमि पूर्वः इति सूत्रं विशेषरूपेण अम प्रत्ययस्य सन्दर्भेण अस्ति. इत्युक्ते प्रथमाद्विवचनस्य अम प्रत्ययः. दैट्स द ओनली प्रत्यय फॉर विच दिस सूत्रम इज एप्लीकेबल. अक वर्णात् अ इ उ रु लु, दैट्स ऑल, अयुन रुलुक. अक वर्णात् अम प्रत्ययस्य अकारे परे पूर्वपरयोः एकः पूर्वरूप एकादेशः भवति. सो राम प्लस अम प्रत्यय अस्ति. there is an akka letter akara. So akara plus akara, there will be a purva rupa, means the left letter will come as the final result. So ramam. Mala plus malam. A plus a is a. This is not savarna dirgha. This is ami purvaha. Purva rupa ekadesha asti. Muni plus e plus a is e. Munim. Nadi plus ई प्लस अ इज नदीम. दीर्घ ई एव तत्र आदेश रूपेण विधीयते. अतः एव अत्र अम इत्यस्य अकारः absorb भवति इत्येव वक्तुमपि शक्यते. सो वॉट एवर इज द लेटर एट द एंड ऑफ द प्रातिपदिकम, दैट लेटर विल डायरेक्टली कम ओवर हियर. द अ इज कंप्लीटली इग्नोर और इट गेट्स absorbed. This is only for akka letters. So a, e, u, ru, and lu. It is not applicable for a, I, o, au. Obviously, we are not going to study the words like a, I, o, au, and so on. And it is not applicable for halantas as well. So marut plus am ityatra purvarupam na bhavati. केवलम अक् वर्णात् अं प्रत्ययस्य अकारे परे पूर्वपरयोः एकः पूर्वरूप एकादेशः भवति. There is a question over here. Is this an apavada of akassavarne dirgha? Akassavarne dirgha ityasya apavadatvena pravartate va? Let's keep this question on hold. I'm not going to answer this question, but I will give you, those of you who are interested, I will tell you how to find the answer to that question towards the end of the class. परंतु इदानीम् अत्र अस्य उत्तरं न ददामि. अग्रे गच्छामः. So that was the ami purva sutram. The second sutram that we are going to study is ngasi ngasoscha. So it's over here, ngasi ngasoscha. ngasi ngasoscha iti sutram ngasi pratyयः इत्युक्ते पंचमी एकवचनस्य प्रत्ययः, तथा च ngसो ngस् प्रत्ययः इत्युक्ते षष्ठी एकवचनस्य प्रत्ययः एतयोः द्वयोः प्रत्ययोः सन्दर्भेण अस्ति. यथा अमि पूर्वः इति केवलं द्वितीयैकवचनस्य प्रत्ययस्य सन्दर्भेण, एवमेव ngसि ngसोश्च इति सूत्रं पंचमी एकवचनं तथा च षष्ठी एकवचनं एतयोः सन्दर्भेण अस्ति. एङ् वर्णात्. एङ् इत्युक्ते ए एंड ओ ओनली, नॉट ऐ एंड औ. ए ओङ् इति प्रत्याहारः. एङ् वर्णात् इत्युक्ते एकारात् ओकारात् ngasi ngas प्रत्ययोः अकारे परे. ऑब्वियसली इट इज ngasi and ngas, akara will be there. So ngasi ngas प्रत्ययो अकारे परे पूर्वपरयोः एकः पूर्वरूप एकादेशः भवति. So a plus a will become a, just like eng of padantadati, and o plus o will become o, again just like eng of padantadati. But here it is not a pada samnya anywhere present, so you cannot use eng of padantadati. So ngasi ngasoscha sutram has been specifically created. अतः एंग वर्णात्.
So let's understand. Purvasmin sutre akka iti asit. Ayun ruluk eong ayun ruluk eong. No, not. Sorry. Ayun ruluk. तस्माद् अनन्तरम् एओङ् इति यत् सूत्रं तस्य सन्दर्भेण ङसिङसोष् इति सूत्रं प्रवर्तते। अतः एङ् वर्णात् ङसिङस् प्रत्ययोः अकारे परे पूर्वपरयोः एकः पूर्वरूप एकादेशः भवति। सो मुनि प्लस ङसि ङसि इति पंचमी एकवचनस्य प्रत्ययः आदौ अङ्गकार्यं करणीयम् अंगकार्ये कृते बिकॉज इन मुनि प्लस ngasi फर्स्ट ऑफ ऑल देयर इज नो एंग लेटर एट ऑल एंग वर्णः एव नास्ति अतः अत्र ngसिङसोष् इति सूत्रमेव न प्रवर्तते परंतु अग्रे गुण एकादेशे कृते मुनि इत्यत्र मुने प्लस अस ngसि इत्यत्र इकारस्य संज्ञा गकारस्य संज्ञा अस इति अवशिष्यते मुने प्लस अस इत्यत्र एंग वर्णात् ngसिङस् प्रत्ययोः अकारे परे पूर्वपरयोः एकः पूर्वरूप एकादेश इत्युक्ते एकारः विधीयते मुने प्लस अस मुनेस मुनेः इति रूपं सिद्ध्यति एवमेव साधु इति शब्दस्य षष्ठी एकवचनं साधु प्लस नस इत्यत्र साधु इत्यस्य ङेर् ङीति इति गुण एकादेश गुणादेशे कृते साधोः प्लस अस ओकारात् अकारे परे ओकार अकारयोः एकादेशः ओकारः साधोस् साधोः इति सिद्ध्यति यदि कश्चन शब्दः मूलरूपेण ओकारान्तः एव अस्ति गो कौ सो गो प्लस ङसि इत्यत्र गो प्लस अस किमपि न करणीयं ङसिङसोष्ठ इति पूर्वरूप एकादेशे कृते गोः इति अन्तिमं रूपं सिद्ध्यति सो यू हैव अमि पूर्वः अकः इत्युक्ते अक् वर्णात् परस्य अमि अचि परतः अम् प्रत्ययस्य यः आकारः अंडरस्टैंड दिस इज वर्ण कार्यम सो केवलम अकारेण सह एव वर्णमेलनं भवति अतः अमि अचि परतः अम् प्रत्ययस्य यः अकारः तस्मिन् परे पूर्वरूपम् एकादेशः पूर्वपरयोः पूर्वरूपम् एकादेशः भवति अक् वर्णात् अम् प्रत्ययस्य अकारे परे दैट इज ऑब्वियस बिकॉज ऑफ आदेव परस्य आल्सो अमि इति सप्तमी अस्ति अतः आदेव परस्य परस्य आदिवर्णस्य इत्युक्ते अम् प्रत्ययस्य अकारस्य दैट्स ओनली व्हाट इज रिटन अचि परतः अकारे परे सो अक् वर्णात् अम् प्रत्ययस्य अकारे परे पूर्वपरयोः एकः पूर्व एकादेशः भवति देवं मुनिं नदीम् इति सर्वाणि रूपाणि सिद्ध्यन्ति there is another interesting example where ama pratyaya is seen not in the dvitiya ekvachanam अन्यदपि एकं स्थलं वर्तते यत्र अम प्रत्ययः अस्माभिः श्रोतुं शक्यः अकारान्त नपुंसकलिङ्गाः ये शब्दाः सन्ति यथा वन पत्र फल मित्र एतेषु शब्देषु सु इति प्रत्ययस्य प्रक्रियायाम् अम इति आदेशः भवति अतोम इति सूत्रम् अस्माभिः अग्रे अध्येतव्यं परन्तु नपुंसकलिङ्गात् यथा नपुंसकलिङ्गात् विहितस्य जस् शस् प्रत्ययस्य शी आदेशः अस्माभिः दृष्टः तथैव अकारान्त नपुंसकलिङ्ग केवलम् अकारान्त नपुंसकलिङ्ग अकारान्त नपुंसकलिङ्ग शब्दात् विहितस्य सु प्रत्ययस्य अम इति आदेशः भवति so that is also the ama pratyaya where this sutram is applicable यथा फल इति शब्दात् सु प्रत्यये कृते सुप्रत्ययस्य अतोम इति अंगकार्यस्य सूत्रेण अम आदेशे कृते फल प्लस अम इत्यत्र देव प्लस अम इति सदृशमेव अमि पूर्वः इति सूत्रेण पूर्वरूप एकादेशे कृते फलम इति सिद्ध्यति while teaching also I am so happy that we are now able to do so many prakriyas just by simple extension of 111 sutras this way you will be surprised yourself that across next 8 classes you will be able to write all those 70 words multiplied by 21 prakriyas flawlessly if you precisely follow the sequence that we are learning so that was ami purvah अग्रे अस्ति ङसि ङसोश्च तत्रापि पदच्छेद अनुवृत्ति इत्यादिकं भवद्भिः अध्येतव्यं केवलं सूत्रार्थं वदामि एङ् वर्णात् ङसिङस् प्रत्यययोः अकारे परे पूर्वपरयोः एकः पूर्वरूप एकादेशः भवति सो मुनि प्लस ङसि और गस् मुनि इत्यस्य एक गुणे कृते मुने इति भवति तत्तु अङ्गकार्यम् अनन्तरं पश्यामः मुने प्लस अस मुनेः एवमेव साधु प्लस ङसि गस साधोः गोः इति सर्वाणि उदाहरणानि अस्माभिः दृष्टानि any questions I'm asking again and again because the class is almost coming to an end so we have enough time so any questions
हाँ, रत्नाकर महोदय। Sorry, Acharya, many questions. नो The वरी। thing is, um, येङ्गि येङ् वर्णात् परे इति उक्तम् आचार्य। हाँ। अत्र पूर्वसूत्रेपि येङ् इति अस्ति वा? How do we पूर्वसूत्रे know that this happens? येङ् वर्णात् परे एव। देयर इज ओ अनुवृत्ति रूपेण अस्ति किल। एङ् इति पूर्वसूत्रे अनुवृत्ति अस्ति, सो दिस कम्स एज एन अनुवृत्ति टु गसिगसोश्च। हाँ, ओके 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 ओके। Okay, so that's what I said. Okay, go through the slide. There will be anuvrutti section, right? Eng, ati. Ati is also coming as an anuvrutti. So akare pare, hraswa akare pare. So ati is also coming as an anuvrutti. Purva ekadeshavati. All this is coming as an anuvrutti. So anuvruttya atra sampurnaha artha sambhavati. Fine, Acharya. Thank you, thank you. Okay, okay. Agre gacchamaha. Now there is one important karyam, completely new to you all. So let's go a little slow. And thankfully I have some luxury of going slow today. So purva savarna dirghaha. पूर्वसवर्णदीर्घः इत्युक्ते सवर्णदीर्घसदृशः एव, परन्तु पूर्ववर्णस्य दीर्घः भवति। इत्युक्ते देयर इज अ पूर्ववर्ण, देयर इज अ परवर्ण, एतयोः एकादेशः भवति। सः एकादेशः दीर्घः अस्ति, सवर्णदीर्घः अस्ति, परन्तु परवर्णस्य सवर्णः नास्ति, केवलं पूर्ववर्णस्य एव सवर्णः अस्ति। यथा इकार, हाइपोथेटिकल एग्जांपल, इकार प्लस अकार इत्यत्र विशिष्टेषु स्थलेषु यणादेशं बाधित्वा पूर्वसवर्ण दीर्घे कृते पूर्ववर्णः इत्युक्ते इकारः तस्य दीर्घः सवर्णः इत्युक्ते ईकारः आदेशरूपेण विधीयते। नदी प्लस शस, सो दीर्घ इकार है अस्ति मूल रूपेण नदी प्लस शस, इत्यत्र नदी प्लस अस पूर्व सवर्ण दीर्घे कृते नदीः, पूर्ववर्ण से दीर्घ तत्र आदेश रूपेण प्रवर्तते, नदीः इति रूपं सिद्ध्यति। वी आर गोइंग टू सी दैट प्रक्रिया इन 2 मिनिट्स। सो अनेन प्रकारेण यः पूर्ववर्णः तस्य दीर्घः सवर्णः। सो पूर्व रूपम मीन्स पूर्ववर्णः तादृशः एव आगच्छति, परंतु पूर्वसवर्ण दीर्घ इत्युक्ते यः पूर्ववर्णः तस्य सवर्णः दीर्घः तत्र विधीयते। कस्यां प्रक्रियायां वर्तते दिस पर्टिकुलर कार्य गिवन बाय द सूत्रम प्रथमयोः पूर्वसवर्णः। एतत् कार्यं तदा एव भवति यदा अक वर्णात् अनन्तरं प्रथमा तथा द्वितीया विभक्त्योः अजादि प्रत्ययः अग्रे अस्ति। प्रथमा विभक्ते अजादि प्रत्यय इत्युक्ते औ एंड जस, जस इज टेक्निकली अस। द्वितीया विभक्ते अजादि प्रत्यय अम, पुनरेकवारम औ एंड पुनरेकवारम अस, बिकॉज शस इज अगेन अस। एतेभ्यः अम इति गतम, किमर्थम अमि पूर्वः इत्यनेन अम इत्यस्य विषये विशिष्टं कार्यमुक्तमस्ति, सो दैट अम इज कंप्लीटली गॉन। सो द ओनली थिंग दैट इज रिमेनिंग is au, which represents au and out, and as, which represent jas and shas. So prathama तथा द्वितीया विभक्त्योः एव अजादि प्रत्यय, सो सु इज आउट ऑफ क्वेश्चन। औ जस अम आउट शस पंच प्रत्यय, तत्र अम इति अपि गतम, किमर्थम अमि पूर्वः इत्यनेन तस्य विषये विशेषः नियमः उक्तः। सो ओनली फोर प्रत्ययास औ एंड आउट together represented as au, and jasa and shasa together represented as as. So akavarnat प्रथमा द्वितीया विभक्त्योः अजादि प्रत्यये परे पूर्वपरयोः एकः पूर्वसवर्ण दीर्घः भवति। हियर इज एन एग्जांपल, मुनि प्लस औ और मुनि प्लस आउट। हाँ, somebody wrote हरि मति मति ही, वेरी गुड, दीज आर एग्जैक्टली द एग्जांपल्स। मुनि प्लस औ और मुनि प्लस आउट पूर्ववर्णस्य दीर्घः भवति। मुनि प्रथमा विभक्तेः द्वितीया विभक्तेः च अजादि प्रत्ययः अक्वर्णः इकार औकारयोः एकः पूर्वसवर्ण दीर्घः, इकारस्य सवर्ण दीर्घः ईकारः। व्हाट अ पावरफुल सूत्रम। बाल प्लस जस
There is Savarna Dirgha possible, but Savarna Dirgha will not happen over here. There is a strong Badhya Badhaka Bhava. We'll talk about it, or I'll let you know how to learn about it. So Bala plus Jasa इत्यत्र Bala plus Asa अकारः तस्मादनन्तरं द्वितीया प्रथमा विभक्तेः अकारः अतः पूर्वसवर्णदीर्घः अकारस्य दीर्घः आकारः बालाः इति सिद्ध्यति नदी प्लस शस इत्यत्र नदी प्लस अस ईकार अकार तत्र द्वितीया विभक्तेः अजादि प्रत्ययः अतः ईकारस्य अकारस्य च ईकारः एव पूर्वस्वर्णदीर्घरूपेण प्राप्नोति नदीः इति सिद्ध्यति एतादृशानि अत्र उदाहरणानि सन्ति विशेषः कः अम् इति द्वितीया विभक्तेः अजादि प्रत्ययः अवश्यमस्ति परन्तु अम् प्रत्यये परे इदं सूत्रं बाधित्वा अमिपूर्वः इत्यनेन पूर्वरूप एकादेशः एव विधीयते and as I mentioned right on the first slide, that point is never to be forgotten. बहुषु स्थलेषु अङ्गाधिकारस्य सूत्रैः अस्य वर्णकार्यस्य बाधा भवति यथा मुनि प्लस औ इति अस्माभिः दृष्टं बाल प्लस जस इति दृष्टं परन्तु मुनि प्लस जस इत्यत्र किं भवति मुनि प्लस जस इत्यत्र यद्यपि प्रथमयोः पूर्वसवर्ण इत्यनेन पूर्वसवर्णदीर्घः सम्भवति तथापि तद् बाधित्वा ह्रस्वस्य गुणः इति सूत्रेण इकारस्य गुण एकादेशे कृते मुने प्लस अस इति स्थिते अग्रे एचो यवायावः इत्यनेन मुनयः इति जायते मुने प्लस अस वन्स यू गेट मुने प्लस अस you cannot use prathamayoho purva savarna because prathamayoho purva savarna requires akka letter a e u ru lu ak इति वर्णः तत्र आवश्यकः अतः ह्रस्वस्य गुणः इति सूत्रेण इकारस्य गुणैकादेशे कृते मुने प्लस अस इति स्थिते अक्वर्णस्य अभावात् तत्र पूर्वसवर्णदीर्घः नैव प्रवर्तते so somebody is asking what happens with nadi plus au. Like muni plus au becomes muni. What happens with nadi plus au? So valid question. What happens with nadi plus au? Let us understand. Purva savarna dirghasya dvau nishedhau staha. There are two specific nishedhas given for the purva savarna dirgha. So there is this 61102. प्रथमयोः पूर्वसवर्ण इति सूत्रम् अस्माभिः दृष्टं तस्य निषेधद्वयं नादीचि न इति अस्ति सो दैट्स द निषेध नादीचि एंड दीर्घाजसि च दीज टू आर द निषेधास ऑन प्रथमयोः पूर्वसवर्णः सो लेट्स स्पेसिफिकली अंडरस्टैंड ईच ऑफ देम सो नादीचि इति सूत्रेण उच्यते अकारात् इच् वर्णे परे अकारात् इत्युक्ते ह्रस्व अवर्णात् न आत् इचि ह्रस्व अवर्णात् इच् वर्णे परे इच् इत्युक्ते अकार आकारं विहाय कोऽपि स्वरः so essentially in the configuration of prathama and dvitiya vibhakti it boils down to au so akarat each varne pare sometimes it will boil down to e also we'll talk about it later but for now in our limited वर्ल्ड ऑफ अंडरस्टैंडिंग औ इति एव प्रत्यय किमर्थमिति चेत् जस इत्यत्र अस अस्ति सो अकार इज नॉट इन इच सो सिमिलरली शस इत्यत्र अस अस्ति सः अकारः इच प्रत्याहारेण अस्ति अतः अकारात् इच वर्णे परे पूर्व सवर्ण दीर्घः न भवति सो उदाहरणं राम प्लस औ इत्यत्र पूर्व सवर्ण दीर्घः न भवति देयरफॉर वृद्धिरेचि इज द फॉल बैक वृद्धि एकादेशेन रामौ इति अंतिमं रूपं सिद्ध्यति सो राम प्लस औ इत्यत्र प्रक्रिया कथं भवति वृद्धिरेचि इत्यनेन वृद्धि एकादेशे प्राप्ते तद् बाधित्वा प्रथमयोः पूर्वसवर्णः इत्यनेन पूर्वसवर्णदीर्घे प्राप्ते नादिचि इत्यनेन पूर्वसवर्णदीर्घस्य निषेधे जाते पुनरेकवारं वृद्धिरेचि इत्यनेन वृद्धि एकादेशः प्रवर्तते I don't know whether I have written this kind of prakriya on the website. Let's see. Many days since I wrote that. So Ramau iti pashyamaha. Tatra see this. प्रथमयोः पूर्वसवर्ण इति पूर्वसवर्णदीर्घे प्राप्ते नादीचि इति तस्य निषेधः and therefore वृद्धिरेचि इति अकार औकारस्य वृद्धि एकादेशे औकारः so in this particular way आत् इत्युक्ते अवर्णात् इत्युक्ते अकारात् why I am saying akara it will be clear in a minute अकारात् इच्
अवर्णे परे इत्युक्ते औ इति प्रत्यये परे पूर्वसवर्णदीर्घा न भवति। अनदर एग्जाम्पल फल प्लस औ इत्यत्र औ इति प्रत्ययस्य शी आदेशः भवति। सो फल प्लस ई इत्यत्रापि ई इति इच् प्रत्याहारे अस्ति। सो दैट वाज आई वाज सेइंग देयर इज एन एग्जांपल ऑफ ईकार आल्सो। सो ईकारः अत्रापि पूर्वसवर्णदीर्घः न भवति, अपितु गुड एकादेशेन फले इति अंतिमं रूपं सिद्ध्यति। सर्वनाम शब्दः अस्ति। वी हैव टू सी सर्वनाम शब्दास इन द वेरी लास्ट क्लास ऑफ द module. So if you go to this, the 50th class is all about sarvanama shabdaha. So tatra sarva iti sarvanama shabdaha, tatra jas pratyय कृते प्रथमा बहुवचनस्य प्रत्ययः जस् प्रत्ययस्य ई शी आदेशः भवति। सो सर्व प्लस ई अत्रापि पूर्वसवर्णदीर्घः न भवति, गुण एकादेशे कृते सर्वे इति सिद्ध्यति। So that's about नादीचि अकारात् अवर्णात् इच् वर्णे परे पूर्वसवर्णदीर्घः न भवति। The immediate next sutram is dirghat jasi cha. So dirghat, dirgha swarat, jasi cha. Ichi also comes as an anuvritti. So dirghat ichi jasi cha. So dirgha swarat इच वर्णे परे इत्युक्ते औकारे परे तथा च जस् प्रत्यये परे पूर्वसवर्ण दीर्घा न भवति। So who is remaining? Au is gone, just is gone, was already gone, out is also gone, and only shas is remaining. So for the dirgha swara like nadi or mala or vadhu, the examples for purva savarna dirgha are only on shas because everything else is eliminated. Dirghat jasi ch, dirgha swarat ich varne pare. So previous condition is included. In addition, just swarne pare purva savarna dirgha न भवति। यथा नदी इति शब्द, नदी इति शब्दः नदी प्लस औ इत्यत्र पूर्वसवर्णः दीर्घः न भवति। दैट वाज समबडी वाज आस्किंग व्हाट हैपेंस विद नदी प्लस औ। दीर्घात् औ इति प्रत्यये परे इच् प्रत्ययः अस्ति, इच् वर्णस्य प्रत्ययः अस्ति, अतः नदी प्लस औ इत्यत्र पूर्वसवर्ण दीर्घः न भवति, अपितु यणादेशे कृते नद्यौ इति रूपं सिद्ध्यति। एवमेव माला प्लस औ दीर्घ स्वरात औ इति प्रत्यय परे। So if the raswa swar is there, Rama plus au, Nadichi will take care of it. If it is the dirgha swara, dirgha plus au, dirghajyasi cha. So mala plus au इत्यत्र औ प्रत्यय से शी आदेशे कृते माला प्लस ई अत्रापि इच् इति प्रत्ययस्य इच् इति प्रत्याहारस्य वर्णः अस्ति, अतः अत्र पूर्वसवर्ण दीर्घः न भवति, गुण एकादेशे कृते माले इति अंतिमं रूपं सिद्ध्यति। And for example for jasa is nadi plus jasa इत्यत्र नदी प्लस अस इति जाते पुनरेकवारं जसि इति विशेष रूपेण निषेधः उक्तः अस्ति, अतः अत्र पूर्वसवर्ण दीर्घः न भवति, अपितु यणादेशे कृते नद्यः इति रूपं सिद्ध्यति। So far so good. Now there is something more interesting that is happening specifically for shasa pratyaya. Shasa प्रत्यय से संदर्भेण पुल्लिंग प्रातिपदिकात राम मुनि साधु एंड सो ऑन, पुल्लिंग प्रातिपदिकात शस प्रत्यय कृते पूर्व सवर्ण दीर्घे कृते. सो यू हैव टू फर्स्ट डू प्रथमयो पूर्व सवर्ण. निषेधास आर ओवर. देयर वर ओनली टू निषेधास, नादीची एंड दीर्घाज्यसी च. निषेधास आर नाउ ओवर. पुल्लिंग प्रातिपदिकात शस प्रत्यय परे पूर्व सवर्ण दीर्घे कृते शस प्रत्यय से सकारस्य नकारादेशः भवति। तस्माच्छसो न पुंसी. So all these sutras are in sequence. You have prathamayoho purva savarnah, tasmaच्छसो न पुंसी, नादीची दीर्घाज्यसि च. So you have नकार सकारस्य नकारादेशः भवति. So राम प्लस शस इत्यत्र राम प्लस अस इति स्थिते राम प्लस अस इत्यत्र मकारस्य पूर्वसवर्ण दीर्घे इत्युक्ते आकारादेशे कृते रामास तत्र रामान् सकारस्य नकारादेशः भवति. दैट्स हाउ योर फाइनल फॉर्म इज क्रिएटेड. मुनि प्लस शस, मुनि प्लस अस, इकार अकारयोः पूर्वसवर्ण दीर्घे इकार से दीर्घा ईकारः, मुनीस सकारस्य नकारादेशे कृते मुनीन. So Sasajushoru who is in Tripadi, this sutra will block that and Sakara will get converted to Nakara. Pitru plus Shasa Pitruna iti atra udaharanani santi.
तस्मात् इत्युक्ते ऐ एम जस्ट रीडिंग द सूत्रम, तस्मात् इत्युक्ते तस्मात् पूर्वसवर्ण दीर्घात्, रैंडम शस प्रत्यय इज नॉट टू बी सब्जेक्ट टू दिस, पूर्वसवर्ण दीर्घे कृते तस्मादनन्तरं विद्यमानस्य शस् प्रत्ययस्य सकारस्य नकारादेशः पुंसि पुल्लिङ्गे एव, पुल्लिङ्गे एव किमर्थं, नदी प्लस शस इत्यत्र नदी प्लस अस पूर्वसवर्णदीर्घे कृते नदीस इत्यत्र तु सकारस्य विसर्गः एव भवति, नदीः, एवमेव मातृः, टाइपिंग मिस्टेक, देयर मस्ट बी दीर्घ ऋकार, एंड शस एव किमर्थम, जस प्रत्ययस्य संदर्भेण न भवति, राम प्लस जस इत्यत्र पूर्वसवर्ण दीर्घे रामास इत्यत्र विसर्गं कृत्वा रामाः इत्येव सिद्ध्यति. So these are basically the four sutras. Prathamayyoho purvasavarnaha tasmat chaso na pumsi nadichi dirghajyasi cha. So here are the sutras. Go over on your own. Prathamayyoho purvasavarnaha akvarnat prathmadvitya vibhaktehe achvarne pare पूर्वपरयोः एकः पूर्वसवर्णदीर्घैकादेशः प्रवर्तते. I have already given the examples. So as I mentioned, adhikara, anuvrutti and so on is for you to study. You already know how to study this. I don't want to spend time on this. अत्र सूत्रे प्रथमयोः इति शब्दः अस्ति. प्रथमयोः इत्युक्ते प्रथमा तथा द्वितीया इत्येव अत्र आशयः. सो दिस सूत्रम इज ओनली एप्लीकेबल फॉर प्रथमा एंड द्वितीया विभक्तिस्. तस्माच्छसो न पुंसि पूर्वसवर्ण दीर्घात् परः यः शसः सकारः तस्य नकारः स्यात् पुंसि. पुल्लिंगे प्रथमयोः पूर्वसवर्ण इत्यनेन पूर्वसवर्ण दीर्घे कृते तस्मात् परस्य शस् प्रत्ययस्य सकारस्य नकारादेशः भवति. सकारस्य किमर्थम, बिकॉज शस प्रत्यय हैज ओनली टू लेटर्स अ एंड स. आउट ऑफ दैट when you do the purva savarna dirgha, a is already gone, a is absorbed in that ekadesha, so only sa is remaining. So pratyasya adeshah bhavati ityukte avashishtasya varnasya eva adeshah bhavati. So shas pratyasya akarah tu purva savarna dirghe bhagam गृह्णाति, तस्मादनन्तरं केवलं सकारः एव अवशिष्टः. तस्मात् परस्य, अतः तस्मात् परस्य इत्युक्ते कृतसवर्ण दीर्घ अकारात् परस्य, पूर्वसवर्ण दीर्घे कृते तस्मात् इत्युक्ते यः पूर्वसवर्ण दीर्घेण आकारः सिद्ध्यति तस्मात् परस्य सकारस्य अत्र नकारादेशः भवति. रामान् मुनीन् एंड सो ऑन आर द एग्जांपल्स. And then you have two nishedhas, nadichi, avarnat, ichi pare purva savarna dirgha na. So rama plus au ityatra purva savarna dirgha na sambhavati. Akarat prathama dvitiyoho ichvarne pare purva savarna dirgha na bhavati. So I have given the examples rama plus au, phala plus au, both of them have been explained. Similarly, dirghajyasi cha ityatra dirgha varnat prathama dvitiyoho इच्वर्णे परे तथा च जस्वर्णे परे. The examples of each varna are au. The examples of jas varna is the jas. So nadi plus au, nadi plus jas इत्यत्र प्रथमयोः पूर्वसवर्ण इत्यनेन पूर्वसवर्ण दीर्घे प्राप्ते दीर्घाज्यसि च इत्यनेन सह निषिध्यते. अग्रे इको यणचि इत्यनेन यणादेशे कृते रूपं सिद्ध्यति. एवमेव माला प्लस औ इत्यस्य उदाहरणम् अपि अस्माभिः दृष्टम्. One last sutram is remaining and a little bit of Shastra, probably 10 more minutes. So if there are any questions, I can take them. Otherwise, we can go ahead. Sudhavalli ji. Devotees, Namaskar Mahoday. Namaste. 17 slide number 17. In that phala plus au. In that au is not a when agama comes, just and shas, she agama comes. For au, how the she will come in? That is Rasva Shi. This is a Dirgha Shi. It's altogether a different sutram. Oh, okay. Sutram is not taught. Okay, that was just Shasoho Shihi. That is Rasva Shi. This is a different sutram, not yet taught. Okay? Dirgha Shi. Dhanyawad. Purnima ji. नमस्कारः महोदय. तत्र सूत्रं नसि नसोश्च अत्र तत्र एङ्गपदान्तादति इति किमर्थं न प्रवर्तते? किमर्थमिति चेत् मुनि प्लस् गसि इत्यत्र मुनि इत्यस्य पदसंज्ञा अस्ति वा?
Is there a non अजादि नास्ति non यकारादि प्रत्यय? अजादि अस्ति नास्ति अजादि अस्ति, भ संज्ञा अस्ति किल, अतः अस्ति अत्र अस्ति एङ्गः पदान्तादति इति न प्रवर्तते. धन्यवादः. Any further questions? This this Varna Karyam in the Subanta Prakriya is very beautiful. I'm going to come to that, but let me finish one sutram. So there is one sutram and there is a little bit of Shastra associated with that sutram. So there is a very unique sutram somewhere in the Subanta Prakriya. It is called Ato Gune 6197. One of the very unique and weird sutram. Ato Gune 6197. It defeats all your expectations. So Ato Gune iti sutrena kimuchyate. अपदांत ह्रस्व अकारात् गुणसम्यके वर्णे परे. इत्युक्ते इफ यू हैव अ ह्रस्व अकार विच इज नॉट एट द एंड ऑफ द पद and if there is a guna letter, so a or o, guna samyake varne pare एतयोः पररूप एकादेशः भवति. So a plus a will become a plus a will become a, and a plus o will become o. This is by ato gune. So a padanta hrasva akarat guna samyake varne pare. So a plus I is not allowed. Only guna samyaka varna. The guna letters are a, and o. So apadanta hrasva akarat, and normal random akara is not acceptable. Apadanta only. So you cannot apply it at the end of the pada. So apadanta hrasva akarat guna samyake varne pare पूर्व परयो एकः पररूप एकादेशः भवति. अकस्वर्णे दीर्घ इत्यनेन उक्तस्य सवर्ण दीर्घस्य अयम् अपवादः. वृद्धिरेचि इत्यस्य अपि अपवादः. So a plus a, it will actually give an a which is the apavada of savarna dirgha, and a plus a will actually give an a. This is an apavada for vruddhi ekadesha. There is also a plus o, because o is also guna. A plus o giving o, but there are no examples. Nowhere in Sanskrit grammar you will find examples of a plus o is equal to o. So that condition can be ignored. There are examples of a plus a is equal to a and a plus a is equal to a. I am going to come to that. And now, as I mentioned earlier, for artascha iti sutrasya pramukhyena prayogaha tinganta prakarane bhavati. एवमेव अत्रापि अतो गुणे इति सूत्रस्य प्रामुख्येन प्रयोगः तिङन्त प्रकरणे भवति. परन्तु एकस्मिन् विशिष्टे एव स्थले अतो गुणे इति सूत्रस्य सुबन्त प्रकरणे प्रयोगः भवति. सो दैट्स व्हाट आई एम गोइंग टू शो. एकस्मिन् विशिष्ट स्थले विशिष्टायां प्रक्रियायां so tada iti sarvanama samnyaka shabdah. We are going to study it all the way towards the end of the course, end of this module. So tada iti sarvanama samnyaka shabdah. Tatra su prathama ekvachane pullinge su iti pratyay krute tada plus sa ityatra. There are a bunch of angakaryas, two angakaryas actually happening one after the other. One angakarya tadosa savanantyayoho will convert ta to sa, and in second angakarya will convert the to a. Don't worry about how they are happening, just pay attention. The first Angakarya converts to sa and second Angakarya converts the to a. In this particular configuration, now you have sa a as a combined state. Sa a ityatra vidyamanaha akaraha apadanta akarah asti. Tasmadanantaram akarah vidyate. A plus a इति अतो गुणे इति अपदांत अकारात् अकारे परे पूर्व सवर्णयो पूर्व परयोः एकः सॉरी पूर्व परयोः एकः पररूप एकादेशः. सो अ प्लस अ बिकम्स अ, स प्लस स बिकम्स सः. सो स इत्यस्य विसर्गः भवति अनन्तरं वृत्तो विसर्गे कृते सः इति सिद्ध्यति. So this is one of the very few examples where you will actually apply ato gune, and I just showed it to give this prakriya. We are going to study this prakriya a little bit later, but I just gave this prakriya to show how this ato gune has to be applied. So I know there is a plus a is equal to a. So obviously the question of how does akasavarne dirgha interact with this and so on, these questions will be in your mind. I'm going to explain that. That's the exact shastra vishay which will probably require 8 to 10 minutes. तस्मात् पूर्वं सूत्रं झटिति पश्यामः. अतो गुणे अपदान्त अकारात् गुणे परे संहितायां पूर्वपरयोः एकः पररूप एकादेशः भवति. So akara plus akara is akara. The example of this tada plus su I have already demonstrated.
Akara plus ekara is ekara. This is very commonly seen in Tiganta Prakaranam. So Vanda iti dhatoho lat lakare uttama purusha ekvachane Vanda plus a vikarana pratyah shapa iti Vanda plus a plus a becomes a, so that's akara plus ekara is ekara. Vande vandavahe vandamahe. So that's the Vande form created. We will learn that when we will go to Tiganta Prakaranam in later modules. And a plus o ityasya udaharanani na santi. The only place where we are applying ato gune in the course is basically tada plus su, no other places, and a tada plus su as well. Now let's talk a little bit shastra, badhya badhaka bhava. What is happening? So there was a question earlier also, the akasavarna ityasya apavadatvena ami purva iti pravartate va, and so on. So essentially, when it comes to these sutras of Subanta Prakaranam, तत्र बहु सुंदर रूपेण बहु विशिष्ट रूपेण बाध्य बाधक भावः भिन्नेषु सूत्रेषु प्रवर्तते. अत्र अतोगुण इत्यस्य संदर्भेण आदौ वदामि, तदनन्तरं सामान्य रूपेण अपि वदामि. अतोगुण इत्यनेन किं भवति? अपदान्त अकारः प्लस अकारः गिव्स अकारः. You have akasavarne dirgha, which is for all akaras. Apadantaha bhavet, padantaha bhavet. So akara plus akara gives akaraha. That's the savarna dirgha. And then you also have prathamayoho purva savarnaha, yatra akaraha plus प्रथमाद्वितीयायाः अकारः तत्र पूर्ववर्णस्य दीर्घः इत्युक्ते अकारस्य दीर्घः आकारः पूर्वसवर्णदीर्घः प्रवर्तते. So this is the three sutras. All of them take one akara, take another akara and generate something else. Ato guna ityanena akara plus akara akaraha. Akas savarna dirgha ityanena akara plus akaraha. Savarna dirgha ekadesha akaraha. प्रथमयो पूर्व सवर्ण इत्यनेन अकारः प्लस प्रथमाद्वितीयायाः अकारः पूर्व सवर्ण दीर्घे आकारः. दिस इज द ऑर्डर 6197 61101 61102. अत्र इदम् अवधेयम्. अतो गुणे इति सूत्रं विशेष रूपेण अपदान्त अकारस्य विषये अस्ति. अकस्सवर्णे दीर्घः इति सूत्रं सर्व प्रकारकस्य अकारस्य विषये अस्ति. अतः अ प्लस अ इत्यस्यां स्थितौ अतो गुणे इति सूत्रम् अकस्सवर्णे दीर्घः इत्यस्य अपवाद रूपेण प्रवर्तते. Please understand, I am using the word apavada. I am not using the word badhaka. There is a difference between badhaka and apavada. I have spent enough time explaining that. If you do not remember, go back to class number 20 and watch that class again. Apavada and utsarga is a simply overlap of the sutras. So, niravakashatvam apavadasya bijam. If you have a bigger circle and if you have a smaller circle inside it, that is apavada. बाधकम is actually blocking. So येन ना प्राप्ते यो विधिरारभ्यते सतस्य बाधको भवति. That's the definition of badhaka. And the reason I am saying this is that not every apavada is a badhaka. Even if somebody is an apavada, it sometimes is not badhaka. We have studied this in class number 20. So what you are seeing on the screen right now is a slide from class number 20. We have seen that when there is an apavada followed by two utsargas, the apavada will be badhaka of both the utsargas. But when there is an apavada in the middle, that apavada, even though by definition it is an apavada of two utsargas, it will block only the previous utsarga. Madhye apavadaha purvan vidhin badhante nottaran. And similarly, if you have an apavada towards the end, even though it is an apavada of two utsargas, it will only block the first utsarga. When you have, when you have an apavada in the beginning and there are two utsargas after that, it will only block the first utsarga. Purastad apavadaha anantaran vidhin badhante nottaran. And when you have apavada all the way towards the end, it will block both the utsargas. So I think I messed up while talking. So let's talk once again. So when you have apavada before the two utsargas, the apavada will block only the first utsarga. So badhakaha kevalam prathamasya. अपवादं तु उभययोः. अतः पुरस्तादपवादाः अनन्तरान् विधीन् बाधन्ते नोत्तरन्त्यनेन केवलं प्रथमस्य उत्सर्गस्य एव अपवादरूपेण. If the apavada is in the middle, still it will only block the first utsarga. Madhye apavadaha purvan vidhin badhante nottaran. And if the apavada is towards the end, it will block both the utsargas.
So understand that we are only saying that ato gune is an apavada of akasavarne dirgha. Similarly, for pratamayoho purvasavarna also, pratamayoho purvasavarna iti sutram akassavarne dirgha iti sutrasya badhakarupeण pravartate. So prathamayoho purvasavarna blocks akassavarne dirgha प्रथमा द्वितीया विभक्त्योः विकारस्य विषये अतो गुणे इति सूत्रं पुनरेकवारं प्रथमयोः पूर्वसवर्णस्य इत्यस्य अपवादरूपेण प्रवर्तते. So you have two utsargas. Akassavarne dirgha is an utsarga. Prathamayoho purvasavarna is an utsarga which is the blocker of akassavarne dirgha. But both of them are the utsargas for ato gune. So ato gune is an apavada because it is an extremely special case. Apadantakara plus akara. Whereas Prathamayoho Purva Savarna is Akara plus Prathama Dvitiyaya Akara. So that's basically Padanta or Apadanta Akara. And Akassavarni Dirgha is again Padanta or Apadanta Akara. So Akassavarni Dirgha Tathacha Prathamayoho Purva Savarna iti dvau utsargau Ato Gune iti Apavadaha. अतः अतो गुणे इति सूत्रम अकस्सवर्णे दीर्घा तथा प्रथमयो पूर्वसवर्णा इत्येतयोः द्वयोः अपवादः अस्ति. And now recollect what we learned in that class 20. You have apavada in the beginning and you have two utsargas at the end. Go back to class 20. You have apavada in the beginning and two utsargas at the end. See how everything is now being collected, joined together. In this particular case, purastad apavadaha anantaran vidhin eva badhante nottaran. If you do not remember, please go back to class 20 and watch it. You cannot forget this. So asyam sthitau बाध्यबाधक भावं ज्ञातुं पुरस्तादपवादाः अनन्तरां विधीन् बाधन्ते नोत्तनान् इति परिभाषा प्रयुज्यते. अस्याः परिभाषायाः आधारेण इदं ज्ञायते यत् अतो गुणे इति सूत्रं केवलम् अकस्सवर्णे दीर्घा इत्यस्य बाधकरूपेण प्रवर्तते. प्रथमयोः पूर्वसवर्ण इत्यस्य बाधकरूपेण न प्रवर्तते. So ato gune will only block akassavarne dirgha and therefore in that prakriya sa a plus a akassavarne dirgha was possible but ato gune is going to block it and prathamayo purvasavarna will not be blocked by ato gune. Ato gune iti sutram prathamayoh purvasavarna ityasya badhaka rupena na pravartate. Therefore rama plus jasa and rama plus shasa ityatra rama plus asa iti sthite akassavarne dirgha. So see how the prakriya happens. When you have rama plus jasa and rama plus shasa, it samnya lope krute rama plus asa iti sthite akassavarne dirgha इत्यनेन अत्र सवर्ण दीर्घा प्राप्नोति. तद बाधित्वा अतो गुणे इत्यनेन पररूप एकादेशः प्राप्नोति. तद परत्वाद बाधित्वा प्रथमयो पूर्वसवर्ण इत्यनेन पूर्वसवर्ण दीर्घ एकादेशे कृते रामाः and रामान इति रूपं सिद्ध्यति. This is a little bit complex. Go and unfortunately I'm teaching it towards the end of the class, but this is the only right place for teaching this. So go over this once again, listen to the recording. Please understand that Badhya Badhaka Bhava in the Subanta Prakaranam is a very intricate and a very beautiful topic. In fact, I have written a full article. This is an extra reading, completely optional. So those who are further interested in the topic of Badhya Badhaka Bhava, I was teaching one of the previous courses and at that point in time, one of the students in that course actually asked me, can you explain the Badhya Badhaka Bhava in the Subanta Prakaranam? So as a response to that, I wrote this article. Those of you who are interested in the theory of Badhya Badhaka Bhava are highly encouraged to visit and read this. Subanta Prakarane Sandhi Sutranam Badhya Badhaka Bhavaha. So I have collected 6 most important sutras. अतो गुणे अकस्सवर्णे दीर्घा प्रथमयो पूर्वसवर्णा इको यणचि आद्गुणा वृद्धिरेचि and I have clearly shown how the Badhya Badhaka Bhava operates over here with all possible examples. So please go over this, those of you who are interested. If you are not interested, just remember that Ato Gune is used in the prakriya of Tad and Etad. Akassavarne Dirgha is used in the prakriya of Panchami Ekvachanam Rama, Ta and so on. Prathamayo Purvasavarna is used in the prakriya of Prathama and Dvitiya. Vidyaji. तत्र अतो गुणे इत्यनेन पररूपं एकादेशं प्राप्ते एकादेशे प्राप्ते पुनः परत्वात् बाधित्वा इति सर्वम् अस्ति. परन्तु तत्र प्रथमयोः पूर्वसवर्णः इति सूत्रं तु उत्सर्गः अस्ति किल महोदय. तत्र अपि बाधकम् इति शब्दम् एव प्रयुज्मः एव. बाधका नास्ति तदेव वदामः. बाधित्वा इत्युक्ते बाधक मीन्स ब्लॉकर.
सो केनापि प्रकारेण बाधः भवति किल, परत्वात् भवति, अन्तरङ्गात् भवति, नित्यत्वात् भवति, अपवादत्वात् भवति, बाध इस् अ ब्लाकर्, सः शब्दः एव प्रयोक्तुं शक्यः। अस्तु अस्तु, तत्र नाम पूर्वसवर्णदीर्घादेशः प्रवर्तते इति अपि वक्तुं शक्नुमः, परन्तु तत्र बाधकः अतो गुणे अन्ते पूर्वसवर्णदीर्घ एकादेशः प्रवर्तते इति साधु, परन्तु कथं प्रवर्तते, अतो गुणे तथा प्रथमयो पूर्वसवर्ण इत्येतयोः मध्ये इत्येतयोः युगोत्प्राप्तिः अस्ति, इत्येतयोर्मध्ये कीदृशः सम्बन्धः इति प्रश्ने कृते परत्वात् तत्र पूर्वसवर्णदीर्घ एकादेशः भवति इति उत्तरम्। अस्तु। सो यू हैव टू डेमोन्स्ट्रेट द परत्व ओवर देयर। किमर्थं परत्व इति चेत् अत्र अयं क्रमः आवश्यकः, अपवादात् अनन्तरं प्रथमः उत्सर्गः, तस्मात् अनन्तरं द्वितीयः उत्सर्गः, अतः अत्र परत्वं वक्तव्यम्। तत्र परं कार्यम् इति किमर्थं न उच्यते महोदय? अत्र विप्रतिषेधः नास्ति, अतो गुणे इति अपवादः, प्रथमयो पूर्वसवर्ण इति उत्सर्गः, विप्रतिषेधः नास्ति। अस्तु, धन्यवादः। रत्नाकर महोदय। Namaskar, Acharya. Acharya, if can we understand like this, where the application of a sutra is on a wider range, that is one aspect, and where the sutra of a particular, the range of a particular sutra is limited, that becomes the Badhaka Sutra of the previous one. Apavad, not Badhaka. That becomes the Apavada. So if you have one sutram of this range and other sutram of this range, it should be strictly inside. Limited and not limited is not good. So if you have one sutram like this and other like this, then it's not Apavada. But if you have one outer circle and one inner circle, then that's Apavada. Okay, go back to class 20. I think sure. No, let me just go a few slides earlier in that class. All this is exactly demonstrated. Look at this. All this is exactly demonstrated in this class. This, the white circle is Utsarga, the gray circle is Apavada. So I recommend, almost, it's being probably when was this class taught? Many months ago, I think. What was the date? March. So 9 months or 6 months ago. So I strongly recommend, please go and watch class number 20 once again. In the light of today's discussion, many things will be newly clear. And then one last point, optional self-study. As I mentioned, every class will have some optional self-study. So Nadichi iti sutre ichi grahanam kimartham krutam asti. There is a very beautiful shastra associated with that, completely optional. So those who are interested can read it, others can ignore. अधोदत्तानां शब्दानां सर्वाः प्रक्रियाः लेखनीयाः. सो आकारान्त पुल्लिङ्गः हा शब्दः, ईकारान्त पुल्लिङ्गः पपी शब्दः, पपी मीन्स सूर्यः, ऊकारान्त पुल्लिङ्गः हूहू शब्दः, हूहू is name of a Gandharva. So these three, all 21 prakriyas or 17 prakriyas, whatever there, you have to write. Most of the cases there will be, or in all cases in fact, there will be only ach sandhis. The stuff that we learned in today's class would be applicable. Any further questions? If not, we will end. श्वस्तनवर्गे त्रिपाद्याः अध्ययनं कुर्मः, त्रिपादिकार्याणि तेषाम् अध्ययनं कुर्मः. So the sutras that we learned today, आटश्च, अमिपूर्वः, ngसिगसोश्च, प्रथमयोः पूर्वसवर्णा, तस्माच्च सोनपुंसि, नादीचि, दीर्घाज्यस्य च अतो गुणे. Here आटश्च is वृद्धि एकादेशः, अमिपूर्वः and ngसिगसोश्च are पूर्व रूपम, प्रथमयोः पूर्वसवर्णा, तस्माच्च सोनपुंसि, नादीचि, दीर्घाज्यस्य च is all in one group for prathama dvitiya vibhakti, and ato gune is pararupam ekadesha. All these we have studied. Somebody is asking 3 multiplied by 21. Yes, so 3 multiplied by 21 means 21 prakriyas for, that's all for today. Yes, so 21 prakriyas for haha, 21 prakriyas for puppy, and 21 prakriyas for hoo. So 3 multiplied by 21 is what you have to do. Small, I mean from next class onwards there will be a bigger list. Today I am only focusing on stuff that is, so for example in prakriya of bala, nadi and so on also, you will use prathamayoh purva savarna and so on, but I am reserving those words for a later case where most of the sutras will be taught. So I don't want to give you homework in a random manner, like bala shabdasya prathama dvivachanam, nadi shabdasya chaturthi ekvachanam and so on. I don't want to give like that.
So I am accumulating them so that I can just give the full word. Like Bala Shabda se Sampurnam Prakriyam Likhata, Nadi Shabda se Sampurnam Prakriyam Likhata. So when the last sutram of that particular word will be taught in the course, at that point in time, I will give that word as the homework. But for now, haha, puppy and hoo, these three words are sufficient. Any questions? If not, samapayamaha. अष्टाध्यै जगन्माता यस्य चित्तात् समुत्थिता वेदानाम् उपकाराय तस्मै पाणिनये नमः. शब्द ब्रह्म समाराध्य कृतवान्यो विलक्षणं सर्वाश्चर्यमिदं शास्त्रं तस्मै पाणिनये नमः. येन धौता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः. धन्यवादः.